नमस्वाये यदा सर्वं शृङ्गगिरि संदर्भ संबन्धे यतः प्रथमं सुब्राय भट्टाः आगताः तदैव आगताः ते एवं सूर्यनारायण भट्टाः पञ्च कक्ष्याः तैः स्वीकृताः अनन्तरम् अधुना उमेशभट्टाः अस्माकं श्री वेङ्कटेश्वर वेदविश्वविद्यालये एते सह आचार्याः भवन्ति मीमांसायाम् अस्माकम् अत्यन्तसुहृद्वर्याः एते अत्र आगताः तेपि सुब्रायभट्टानां शिष्याः तत्रैव कुल अधीतवन्तः सुब्रायभट्टानाम् एवं देवनाथाचार्याणां सविधे अधीतवन्तः अस्माकं देवनाथाचार्याः गुरुचरणाः सन्ति तेषामपि सविधे एते अधीतवन्तः अस्माकं महेशस्य अधुना शोधकार्ये ते एव मार्गदर्शकाः भवन्ति एतादृशाः अधुना अत्र समागताः यद्यपि बुधवासरे एव तैः आगन्तव्यमासीत् पठनीयमासीत् तथापि यतः असन्दर्भवशात् नैव आगन्तुं शक्ताः तदानीम् अधुना अस्माकं सौभाग्यवशात् अत्र आगताः अन्यच्च अत्र लोकल् भवन्ति अतः अस्माभिः यदा यदा अपेक्षते तदा तदा आह्वयामश्चेत् अवश्यम् आगमिष्यन्ति कुलपतिवर्याः अपि एतानेव आह्वयन्ति सर्वेषु विषयेषु अधुना इति न मुरलीधरशर्मामहाभागाः अपि एवमेव कृतवन्तः अतः एतेभ्यः अस्माकं कार्यशालापक्षतः विश्वविद्यालयपक्षतः विभागपक्षतस्य स्वागतं व्याहरामि धन्यवादाः अधुना आगच्छन्तु कृपया आगत्य पाठयन्तु अपेक्षा यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम् श्रीगुरुभ्यो नमः। प्रायः एतावत्पर्यन्तं न्यायप्रकाशे विशिष्य विनियोगविधिविषये विचारः प्रवृत्तः अन्यैः पाठितः। तत्र श्रुतिलिङ्ग प्रमाणयोः विचारः पूर्वमेव प्रवृत्तः। श्रुत्या कथं विनियोगः भवति, लिङ्गेन कथं विनियोगः भवति, श्रुतिलिङ्गयोः कस्य प्राबल्यम्, अनन्तरं लिङ्गवाक्ययोः कथं प्राबल्यं कस्य प्राबल्यम् इत्येवम् अनेके विषयाः अत्र ग्रन्थानुसारम् उपस्थापिताः। वाक्यस्य विषयेपि प्रायः आरम्भः जातः। यथा श्रुतं वाक्यस्य विचारः प्रातःकाले किञ्चिदेव कृतः इति, तथापि एकवारं किञ्चिदेव कृतमस्ति इत्यतः पुनः एकवारं सामान्यरूपेण लक्षणम् उक्त्वा अग्रे गच्छामः। तत्र समभिव्याहारो वाक्यं, समभिव्याहारो वाक्यम् इत्युक्ते समभिव्याहारं नाम अग्रे दत्तमस्ति तत्रैव। समभिव्याहारो नाम साध्यत्वादिवाचक द्वितीयाद्यभावेपि वस्तुतः शेषशेषिणोः सहोच्चारणम् इति। अत्र साध्यत्वादिवाचक द्वितीयाद्यभावे इति उक्तम्। साध्यत्वादि वाचक द्वितीयादि अभावे अपि शेषशेषिणोः सहोच्चारणम्, अंगप्रधानयोः गुणगुणिनोः सहोच्चारणं यत्र भवति तत् वाक्यम् इति। अत्र
साध्यत्वादिवाचकम् अस्ति चेत् किं भवति इत्युक्ते वाक्येन विनियोगः न भवति। केन विनियोगः भवति इत्युक्ते श्रुत्यादि श्रुतिप्रमाणेन भवति भवितुमर्हति। यतोहि तत्र व्रीहीन् प्रोक्षति, व्रीहीन् अवहन्ति, व्रीहिभिर्यजेत इत्यादिषु द्वितीय तृतीयादि विभक्तयः सन्ति। अतः तत्र साक्षात् विनियोगः सिद्ध्यति। यत्र वाक्यं भवति इति उच्यते चेत् यत्र साध्यत्वादि साध्यं वा साधनं वा निर्दिष्टरूपेण न उक्तमस्ति वाक्ये विधिवाक्ये द्वितीय तद्बोधकं द्वितीया विभक्तिर्वा तृतीया विभक्तिर्वा चतुर्थी विभक्तिर्वा एवं प्रकारेण विभक्तयः अपि न सन्ति तस्मिन् संदर्भेपि अस्माभिः अंगत्वं वक्तुं शक्यते। अंग अंगिनोः संबंधं अनेन प्रमाणेन वाक्य प्रमाणेन वक्तुं शक्यते इति अस्य अर्थः। एवं प्रकारेण कुत्र इत्युक्ते उदाहरणं दत्तमस्ति यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इति। यस्य पर्णमयी जुहुः भवति न स पापं श्लोकं शृणोति। पर्णमयी इति शब्दस्य पर्णमयी पालाश पालाश वृक्ष काष्ठेन निर्मित जुह्वा यदि आज्यादि ग्रहणं कृत्वा होमादिकं क्रियते चेत् न स पापं श्लोकं शृणोति इत्युक्ते अपयशः तस्य न भवति। अपयशः अपकीर्तिर्वा न भविष्यति अर्थात उत्तमं भवति। अर्थवादवाक्यम् एतत्। अनेन पालाश शकल निर्मित जुहुः यदस्ति तस्य तावत् प्रशंसा क्रियते। जुहुः प्रकारान्तरेणापि साधयितुं शक्यते। जुहुः इत्युक्ते जानाति खलु यज्ञसाधनं यद् हविर्धारणं भवति आज्यस्य तावत् धारणं क्रियते अवधानार्थम् उपयुज्यते। तादृश जुह्वा एव होमः अनुष्ठेयः तेन तावत् किं भवति अपयशः अपकीर्तिः न भवति इति अस्य वाक्यस्य तात्पर्यार्थः। एवं अत्र हि न द्वितीयादि विभक्तिः श्रूयते। अत्र द्वितीयादि विभक्तिः नास्ति यथा पूर्वमुक्तमस्ति तथा। द्वितीयादि विभक्ति अस्ति चेत् तेनैव अंगत्वं बोधयितुं शक्यते स्म। इदानीं तथा अत्र नास्ति। तस्मिन् संदर्भे केवलं परिणता जुह्वोः समभिव्याहारमात्रं। समभिव्याहार इत्युक्ते एकस्मिन्नेव वाक्ये अंग अंगिनोः बोधः। परिणता अनन्तरं जुहुः द्वयोः अपि तत्र पाठः अस्ति एकस्मिन्नेव वाक्ये। अतः प्रमाणान्तराणां अपेक्षया एतत् भिन्नं भवति। अतः सर्वदा षट्प्रमाणानि तावत् भिन्नानि एव भवन्ति। तदर्थमेव तादृश तथा प्रमाणानि अङ्गीकृतानि सन्ति। सत्यम्। अतः परिणता जुह्वोः एकस्मिन् वाक्ये सह विधानात् एकस्मिन् वाक्ये एव पाठः अस्ति इति कृत्वा तद्दृष्ट्वा अत्र निर्णयः क्रियते। किं निर्णीयते? तस्मादेव च परिणतायाः जुह्वाङ्गत्वम्। जुहुः केन निर्मिता भवति इत्युक्ते परिणता विशिष्ट काष्ठेन पालाश काष्ठेन जुहुः निर्माणं क्रियते चेत् तेन तावत् अपयशः न भवति तद्विनियोगेन। न च अनर्थक्यम्। एवं उच्यते चेत् कदाचित् अनर्थकं स्यात्। किम् अनर्थक्यं भवति? इदानीं साधनानि वृक्षकाष्ठविशेषत्वेन बहूनि विधीयन्ते। तान् विहाय अनेनैव क्रियते चेत्
वर्णता जुह्वोः उपयोगः क्रियते चेत् अनर्थकं भवति इति उच्यते चेत् तत्र किम् उच्यते? जुहुशब्देन अपूर्वलक्षणात्। अत्र अपूर्वार्थम् अत्र जुहु वर्णता विशिष्ट जुहुः उपयुज्यते इति कथनेन तावत् फलमपि लब्धं भवति। अपूर्वार्थत्वं वर्णता जुह्वा तावत् अपूर्वं सिद्ध्यति, अन्येन तथा अपूर्वं न सिद्ध्यति। काष्ठान्तरेण यदि जुहु निर्माणं कृत्वा अस्माभिः उपयुज्यते चेत् तत् तावत् यदुक्तं फलम् अस्ति तन्न लभ्यते इत्यर्थः। अतः अपूर्वनिमित्तम् अस्माभिः जुह्वा एव तत्र पलाश काष्ठनिर्मित जुह्वा एव होमे उपयोगः कर्तव्यः इति अनेन अपूर्व साधनत्वम् अस्य अस्ति इति ज्ञायते। तस्मादेव च पूर्णतायाः जुह्वकत्वं न च अनर्थक्यं एवं कथनेन तावत् अनर्थकत्वं नास्ति। किं स्वीक्रियते अनर्थकत्वपरिहाराय इत्युक्ते जुहुशब्देन अपूर्वलक्षणात् इति अपूर्वं तावत् तत्र लक्ष्यते इति कृत्वा अनेन अस्माकं कृते जुह्ु पलाशकाष्ठनिर्मित जुह्वा एव तत्र विनियोगः कर्तुं शक्यते इति वाक्यस्य उदाहरणं यदुक्तमस्ति तत्र सार्थक्यम् उक्तं भवति। तदयं वाक्यार्थः कथं भवति इत्युक्ते वर्णतया अवत्तहविर्धारणद्वारा यदपूर्वसाधनं तद्भावयेत्। वर्णतया अवत्तहविर्धारणद्वारा इति कथनेन किं भवति इत्युक्ते अवत्ता इति शब्देन तावत् अवदानं। हवि तावत् देवताम् उद्दिश्य तत्र अग्नेयजुष्ट यथा सामान्यरूपेण अग्नेयजुष्टं निरूपयामि सूर्यायजुष्टं निरूपयामि एवं प्रकरण तावत् तत्तद् देवता नाम देवताम् उद्दिश्य हविः तत्र स्थाप्यते। हवेः तावत् अवदानं विभागः क्रियते। जुहुः अपि यस्यां तावत् जुहुः यदस्ति तत्र तावत् हविर्धारण द्वारा हविः अवधानं कृतं यद् हविः भवति तस्य तावत् धारणेन किं भवति इत्युक्ते अपूर्वसाधनत्वं सिद्ध्यति, अन्यथा न सिद्ध्यति। इदानीं जुहुः मम गृहे अस्ति, तत्र पालाशशाकनिर्मितः एव अस्ति, तेन तावत् अस्माभिः किं तादृशम् अपकीर्तिं न प्राप्नुमः इति वदामः चेत् तथा नास्ति। जुहु तस्य सार्थक्यं कथं सिद्ध्यति इत्युक्ते अवत्तहविर्धारणद्वारा एव सिद्ध्यति। अर्थात् क्रियायां तस्य विनियोगः यदा भवति तदा एव तादृशी किं भवति जुह्वोः तावत् उपयोगः सार्थकत्वं सिद्ध्यति। तदा एव अपूर्वसाधनत्वं भवति तस्य, अन्यथा अपूर्वसाधनत्व शब्दः न युज्यते। गृहे अपि काष्ठादिकं निर्मितं भवेत् किन्तु तेन तावत् विनियोगः अभावात् तस्य तावत् तथा साधनत्वं तथा फलं न सिद्ध्यति इति अत्र आशयः। अतः किमुच्यते? वर्णतया अवत्तहविर्धारणद्वारा यद् अपूर्वसाधनं तद् भावयेत्। यद् अपूर्वसाधनम् अस्ति तत् तावत् भावयेत्। जुह्वा तावत् अवत्तहविर्धारणद्वारा वर्णता जुह्वा अवत्तहविर्धारणं कृतस्य तावत् किं भवति इत्युक्ते अपूर्वसाधनत्वं सिद्ध्यति। तेनैव तावत् तस्य सार्थक्यं। वर्णतायाः किं सार्थक्यं किमर्थं क्रियते इत्युक्ते अपूर्वसाधनत्वनिमित्तम्। अपूर्वं तत्र फलम्। अतः किं भवति? काष्ठान्तराणां तावत् तत्र निराशः भवति। काष्ठान्तरेण तावत् जुहुः निर्मितम् अस्ति चेत् तेन तावत् तथा फलं न सिद्ध्यति इत्यर्थः। एवञ्च पूर्णतया यदि जुहुः क्रियते तदैव तत् साध्यम् अपूर्वं भवति, न अन्यथा गम्यते इति न पूर्णतायाः वैयर्थ्यम्। एवञ्च तदेव पुनः उच्यते किमुक्तं? पूर्णतया यदि जुहुः क्रियते पूर्णता काष्ठविशेषेण पलाशकाष्ठविशेषेण जुहुः क्रियते तदैव तत् साध्यम् अपूर्यं भवति।
तदा एव तत्साध्यम् अपूर्वं तावत् साधितं भवति। अपूर्व साधनत्वं तस्यैव भवति। पूर्णता विशिष्ट जुहुः यदस्ति तस्यैव भवति, न अन्यथा। अन्यथा तावत् केवलं स्थापितमस्ति गृहे हविर्धारणं न कृतं तादृशं जुहुः मम सविधेऽपि अस्ति गृहेऽपि अस्ति इति उच्यते चेत् तेन तावत् प्रयोजनं नास्ति इत्यर्थः। अर्थात अवत्त हविर्धारणम् अपेक्षते, पूर्णता विशिष्ट तावत् जुहुः अपेक्षते। तादृशं तावत् किं भवति इत्युक्ते तत् केन उक्तमस्ति इत्युक्ते वाक्ये उक्तमस्ति। अतः वाक्यप्रमाणम् इति अत्र अस्माभिः स्वीक्रियते। अवत्त हविर्धारणद्वारेति अवश्यं वक्तव्यं पुनः वदन्ति। अवत्त अवत्त इति शब्दस्य पुनः पुनः अस्माभिः श्रूयते अत्र। अवत्त इत्युक्ते अवदानं कृतम्। अवदानम् इत्यस्य अर्थः पुनः वदामः चेत् इदानीं हविः अस्ति, तस्य तावत् देवताम् उद्दिश्य अस्माभिः स्थाप्यते। यतोहि सर्वम् एकत्र एव स्थापयितुं न शक्यते खलु। देवतान्तराणि अपि भवेयुः कदाचित्। इदानीम् अग्नये जुष्टं निरूपयामि, अग्निदेवताकत्वं हविः, इदं हविः, एवं रूपेण अस्माभिः स्थाप्यते खलु। तद् धृतं भवति जुहुः। तत्र आज्यं विशिष्य, यतोहि जुह्वा तावत् आज्यस्य ग्रहणसामर्थ्यमस्ति, सत्यं वा? अतः जुहुपात्रं यदस्ति, जुहुः साधनं यदस्ति तत्र हवि धारणं अवत्त हविर्धारणं क्रियते। अवदानं कृतं यदस्ति, विभागं कृतं यदस्ति तादृशं हविः तत्र स्थापितं भवति चेत् तस्य तावत् विनियोगः भवति। तद् धारणद्वारा एव तस्य अङ्गत्वं पूर्णतायाः। पूर्णता जुहुः। अङ्गत्वं कथम् इत्युक्ते यदा हविर्धारणार्थं तस्य उपयोगः क्रियते तदा एव। अवगतं वा? अन्यथा श्रुवादिष्वपि पूर्णतापत्तेः। यदि अवत्त हविर्धारणमिति न वदामः तदा यज्ञे तावत् श्रुवादिकमपि भवति। श्रुवा, उपभृत्, ध्रुवा इत्यादीनि तत्र पात्रविशेषाणि इत्यादयः पात्रविशेषाः अपि भवन्ति। तेषामपि पूर्णता आपत्तिः स्यात्। पूर्णतापत्तेः पूर्णता तावत् तत्र न गच्छति। यतोहि अत्र यस्य पर्णमयी जुहुर्भवति इत्यत्र केवल जुहुः विचारः एव अस्ति। जुहुः शब्दः एव कथितः अस्ति, अन्येषां तत्र कथनमपि नास्ति। हविर्दानमपि जुहुः मध्ये एव अत्र उक्तमस्ति, न अन्येषाम्। अतः अन्येषां तत्र प्रस्तावः न भवति इत्यर्थः। अवगतं वा किञ्चित्? अनन्तरं सा च इयं पूर्णता अनारभ्यादीता न सर्वक्रतुषु गच्छति। अत्र अनारभ्यादीता, अनारभ्यादीता इत्युक्ते यस्मिन् कस्मिन् प्रकरणे अपि स्पष्टरूपेण न निर्दिष्टरूपेण उक्तं नास्ति। अर्थात् यत्र कुत्रापि यस्मिन् कस्मिन्नपि प्रकरणेपि अस्य प्रवेशः भवितुम् अर्हति। न आरभ्य अत्रैव अस्य पाठः इति बन्धनं नास्ति अस्य। अतः अनारभ्य विधिः अस्य तावत् नामान्तरम् अनारभ्य विधिः। सा च इयं पूर्णता अनारभ्यादीता न सर्वक्रतुषु गच्छति। सर्वेषु तावत् क्रतुषु यज्ञेषु तावत् अस्य गमनं न भवति। विकृतिषु चोदकेन अपि प्राप्ति संभवेन विरुक्तत्वापत्तेः। इत्युक्ते विकृत सर्वेषु क्रतुषु न गच्छति इत्युक्ते यज्ञानां द्वैविध्यम् अस्माभिः द्रष्टुं शक्यते। प्रधानरूपेण प्रकृतियागाः विकृतियागाः इतोपि सन्ति। केवल विकृतयः अनन्तरम् अनुभयः। प्रकृतिः विकृतिः प्रकृति विकृतिः अनन्तरम् अनुभयम्। एवं प्रकारेण यज्ञानां तावत् विभागः प्रदर्शितः अस्ति। अत्र किं वदन्ति इत्युक्ते सर्वेषु इत्यस्य अर्थः भवति प्रकृतौ अपि गच्छति विकृतौ अपि गच्छति इति वदामः चेत् किं भवति? सर्वेषु गच्छति इति अर्थः।
अत्र सर्वेषु न गच्छति इति उक्तम् अर्थात् कुत्र गच्छति केवलं प्रकृतावेव गच्छति न तु विकृतौ अवगतं वा विकृतौ किमर्थं न गच्छति विकृतौ अपि अपेक्षते खलु इत्युक्ते विकृतौ तावत् अतिदेशात् प्राप्यते अतिदेश शब्दः श्रुतः प्रायः पूर्वमपि आगतः प्रकृतिवत् विकृति कर्तव्या इति शास्त्रानुसारं तावत् प्रकृतौ पठितानां पदार्थानां विकृतौ तावत् अतिदेशात् सिद्धिः भवति न तु उपदेशात् अतः पूर्णतायाः तावत् विधानं कुत्र भवति इत्युक्ते केवल प्रकृतावेव भवति प्रकृतौ भवति चेत् विकृतौ अतिदेशात् आगच्छति पुनः विकृतौ तस्य विधानस्य अपेक्षा नास्ति अतः एव अतिदेशशास्त्रं नो चेत् अतिदेश अध्यायः एव नापेक्षितः अतिदेश वा ऊहो वा आगे अग्रे उपदेशषट्कम् अस्ति अनन्तरम् अतिदेशषट्कम् अस्ति अतिदेशषट्कस्य अवसरः कः भवति सर्वत्र एवमेव गच्छति चेत् अतः अत्र एवं रूपेण अनारभ्यादीतानां तावत् प्रकृतावेव निवेशः विकृतौ कथं तस्य तावत् सिद्धिः भवति इत्युक्ते अतिदेशात् भवति अन्यथा किं भवति द्विरुक्तत्वं भवति कारणं किं प्रकृतितः विकृतौ गच्छति पुनः विकृतौ अपि विधीयते इति स्वीकार्य किं भवति द्विरुक्त वारद्वयं तस्य तावत् विधानं भवति तत्तु न इष्टम् अतः एव उच्यते विकृतिषु चोदकेनापि प्राप्तिसम्भवेन द्विरुक्तत्वापत्तेः वारद्वयं तावत् तस्य अवकाशः नास्ति यतोहि प्रकृतौ विद्यमानस्य विकृतौ अतिदेशेनैव सिद्धिसम्भवे पुनः तावत् विकृतौ अस्य विधानस्य अपेक्षा न भवति इत्यर्थः अतः द्विरुक्तत्व दोष अपि भवति तन्निवृत्तत्वं केवल किं वदन्ति पूर्णता अनारभ्यादीता न सर्वक्रतुषु गच्छति केवलं प्रकृतावेव गच्छति इति अत्र उक्तमस्ति किन्तु प्रकृतिषु तदुक्तं प्रकृतौ वा अद्विरुक्तत्वात् इति सूत्रं प्रकृतौ वा इति सिद्धान्तसूत्रं प्रकृतौ एव प्रकृतावेव भवति किमर्थम् अद्विरुक्तत्वात् अद्विरुक्तत्वं नाम विरुक्तिदोष रहितत्वं विकृतौ गच्छति चेत् विरुक्तत्व दोष सहितं भवति अतः अनेन तावत् अनारभ्यादिता पूर्णतायाः कुत्र निवेशः इत्युक्ते केवलं प्रकृतिषु निवेशः इति अनेन सिद्धं भवति इदानीम् अग्रे किञ्चित् अस्यैव विचारः अग्रेपि अनुवर्तते कथम् इत्युक्ते यत्र विकृतिः यतो अङ्गानि गृह्णाति सा प्रकृतिरिति न प्रकृतिशब्देन विवक्षितम् इदानीं प्रकृति इत्यस्य अर्थः कः पुनः विचारः क्रियते यतोहि सन्दर्भः तत्र आगतः विकृतिः यतो अङ्गानि गृह्णाति सा प्रकृतिरिति न प्रकृतिशब्देन विवक्षितम् विकृतिः यतः अङ्गानि गृह्णाति सा प्रकृतिः इति वक्तुं न शक्यते एवं प्रकृतिशब्दस्य तावत् लक्षणं वक्तुं न शक्यते तथा उच्यते चेत् किं भवति इत्युक्ते गृहमेदीये पूर्णतायाः अप्राप्ति प्रसंगात् गृहमेदीये इष्टिः अस्ति गृहमेदीये इष्टिः कुत्र अस्ति इत्युक्ते चातुर्मास्ये चातुर्मास्यम् इति इष्टिविशेषः तत्र चत्वारि पर्वाणि भवन्ति वैश्वदेव वर्णप्रकाश साकमेध शुनासीर्य चत्वारि पर्वाणि चातुर्मास्ये भवन्ति इष्टिविशेषाः दर्शपूर्णमासयो विकृतिः भवति तत्र चत्वारि पर्वाणि सन्ति वैश्वदेव वर्णप्रकाश
साकमेद शुनासीरीय इति तत्र तृतीये पर्वे साकमेद पर्वे किं भवति इत्युक्ते गृहमेदीय इष्टिः अस्ति। चातुर्मास्येषु तृतीये साकमेदे पर्वणि मरुद्भ्यो गृहमेदिभ्यः सर्वासां दुग्धे सायं ओदनम् इति वाक्येन विहितो इष्टिः गृहमेदी इष्टिः गृहमेदीय इष्टिः। अत्र पूर्णतायाः अप्राप्तिः कथं भवति इत्युक्ते गृहमेदी इष्टिः न प्रकृतिः न विकृतिः। यतोहि तत्र अपेक्षितानाम् अङ्गानां सर्वेषां तावत् उपदेशादेव दर्शपूर्णमासवत् प्राप्तिः तत्रैव अस्ति। अतः प्रकृतित्वं न तस्य तावत् येन केनापि पुनः तत्र अङ्गानाम् अतिदेशस्य अपेक्षा न भवति इति कृत्वा तस्य प्रकृतित्वम्। अनन्तरम् इतः अपि अन्यानि कर्माणि अन्येषां तावत् कर्मणाम् अनुष्ठानार्थम् अथवा कथं भावाकाङ्क्षां पूरयितुम् अङ्गानाम् अतिदेशः अपि न भवति। अतः अनुभयात्मकं भवति। इति कृत्वैव किं वदन्ति एते विकृतिः यतो अङ्गानि गृह्णाति सा प्रकृतिरिति न वाच्यं न वक्तव्यम्। विकृतिः यतः अङ्गानि गृह्णाति सा प्रकृतिः इति कथनेन किं भवति अस्य तावत् इतः अङ्गानाम् अतिदेशः कुत्रापि न भवति। तर्हि अस्य प्रकृतित्वं नास्ति वा? प्रकृतित्वं विकृतित्वम् उभयमपि यस्य तावत् गृहमेदी इष्टेः वास्तविकरूपेण नास्ति अनुभयात्मकम् इति उच्यते। प्रकृतिशब्दस्य अर्थनिर्वचनं विकृतिः अङ्गानां ग्रहणं करोति चेदेव प्रकृतिः इति कथनेन तावत् गृहमेदी इष्टिमध्ये किं भवति इतः अङ्गानां विकृत्यर्थं तत्र अतिदेशः न भवति। स्वतन्त्ररूपं कर्म अस्ति। अतः प्रकृतिशब्दस्य अन्वयः तत्र तावत् न भवति। तथा कथनेन किं भवति प्रकृतावेव पूर्णतायाः निवेशः इत्युक्तत्वात् तर्हि पूर्णतायाः प्रकृतौ निवेशः अत्र न सिद्ध्यति। अतः किं वदन्ति गृहमेदीये पूर्णतायाः अप्राप्तिप्रसङ्गः। गृहमेदीय इष्टिमध्ये तत्रापि अप्राप्तिप्रसङ्गः भवति। विकृतिर्यतो अङ्गानि गृह्णाति सा प्रकृतिः इति कथनेन। किं वदन्ति कथं तस्य तावत् अन्वयं वदन्ति प्रकृतिशब्दस्य किं लक्षणं वदन्ति इति अग्रे उक्तमस्ति। किमुक्तं न हि गृहमेदीयात् काचन विकृतिः अङ्गानि गृह्णाति। तदेव मया उक्तं गृहमेदीयातः तत्र अङ्गानां विकृत्यर्थम् अतिदेशः येन केनापि न प्राप्तः। अतः गृहमेदीयात् काचन विकृतिः अङ्गानि न गृह्णाति न हि गृह्णाति प्रमाण अभावात्। किन्तु चोदकाद् यत्र न अङ्गप्राप्तिः तत् कर्म प्रकृतिशब्देन विवक्षितम्। चोदकात् इत्युक्ते अतिदेशशास्त्रात् यत्र न अङ्गप्राप्तिः भवति सा प्रकृतिः इति कथनम् अत्र उचितं भवति। तेन कथनेन किं भवति गृहमेदी इष्टिमध्ये अङ्गानां तावत् अन्यस्मात् प्राप्तिः न भवति। अनन्तरम् इतः अपि अन्येषां कृते अतिदेशरूपेण अपि न गच्छति। अतः अनुभयात्मकं कर्म अस्ति इति कृत्वा अकस्मात् तत्र जुहुः अस्ति चेत् तत्र कुत्र गृहमेदीये तस्य तावत् पूर्णता विशिष्टजुहुः भवति वा इति चेत् तत्र अवश्यं पूर्णतायाः जुहुभङ्गत्वं यदुक्तमस्ति तस्य तावत् गृहमेदी इष्टिमध्येपि जुहुः अस्ति। तत्र तावत् प्रवेशः भवितुम् अर्हति। तदा अयं नियमः न युक्तः भवति। कः नियमः अनारभ्यादीतानां केवल प्रकृतावेव निवेशः।
इति नियमः यः कथितः अस्ति सः नियमः तत्र न युज्यते यतोहि तस्य अपवादरूपेण गृहमेदीय इष्टिः न कस्यापि प्रकृतिः न कस्यापि विकृतिः किन्तु तत्र परिणता विशिष्टजुहुः उपयुज्यते परिणतायाः जुह्वङ्गत्वं यदि यदुक्तमस्ति तस्य तावत् तत्रापि उपयोगः भवति इति अनेन तावत् परिणतायाः जुह्वङ्गत्वं तत्रापि युक्तः भवति इति साधितम् यथा दर्शपूर्णम अत्र किं प्रकृत्यर्थः कः प्रकृतिलक्षणं किम् इत्युक्ते अत्र चोदकात् यत्र न अङ्गप्राप्तिः तत्कर्म प्रकृतिशब्देन विवक्षितम् चोदकात् अङ्गप्राप्तिः यत्र न भवति अतिदेशात् अङ्गप्राप्तिः न भवति अतिदेशशास्त्रनियमानुसारं सा प्रकृतिः इति शब्दः इति लक्षणं तावत् युक्तः भवति विकृतिर्यतो अंगानि गृह्णाति सा प्रकृतिः इति कथनम् अपेक्षया चोदकात् यत्र अंगप्राप्तिः न भवति सा प्रकृतिः इति कथनं योग्यम् तथा कथनेन गृहमेदीयेऽपि तावत् जुहु यदस्ति तस्य तावत् पर्णत्वं सिद्ध्यति पर्णताविशिष्टजुहोः तावत् उपयोगः भवितुम् अर्हति अंगत्वं सिद्ध्यति उदाहरणं तत्र दर्शपूर्णमासौ चोदकात् अंगप्राप्तिः नास्ति दर्शपूर्णमासौ यतोहि समग्राङ्गोपदेशः तत्र अस्ति एवमेव गृहमेदीयेऽपि समग्राङ्गोपदेशः अस्ति अतः दर्शपूर्णमास प्रकृति लक्षणं यदा वदामः तत्र उदाहरणत्वेन अस्माभिः दर्शपूर्णमासः मासेष्टिः सर्वासाम् इष्टीनां प्रकृतिः इति उच्यते कारणं किं समग्राङ्गोपदेशः अस्ति अपेक्षितानाम् अङ्गकलापानां तावत् तत्र उपदेशेनैव सिद्धिः अस्ति कथं भावाकाङ्क्षा उपदिष्टा अङ्गैरेव तत्र पूर्यते अतः तत्र प्रकृतिः इति उच्यते तत्र हि न चोदकात् अङ्गप्राप्तिः तत्र इत्युक्ते दर्शपूर्णमासयोः चोदकात् अतिदेशशास्त्रात् वा प्रमाणान्तरेण वा तत्र तावत् अंगानां प्राप्तिः नास्ति साक्षात् शुद्ध्या एव विनियोगः तत्र पठितः अस्ति प्रकरण पठितैरेव अंगैः नैराकाङ्क्ष्यात् प्रकरणे पठितैः तावत् अंगैः आकाङ्क्षा कथं भावाकाङ्क्षा तत्र पूरिता भवति कथं भावाकाङ्क्षायाः पूर्णं भवति प्रकरणे पठितैः अंगैः एव अतः अतिदेशस्य चोदकात् अंगानाम् अतिदेशस्यापि प्राप्तिः तत्र न अपेक्षते यथा दर्शपूर्णमासेष्टेः स्वतन्त्रत्वमस्ति तद्वत् गृहमेदीयेष्टे अपि स्वतन्त्रत्वमस्ति इति कृत्वा गृहमेदीयेष्टि मध्ये पूर्णतायाः विधानं भवति इति पूर्णताजुह्वोः विधानं भवति इति वक्तुम् अयम् अत्र आरब्धः अनन्तरम् अन्यदेकम् उक्तमस्ति केवल अनारभ्यादीतानां प्रकृतावेव निवेशः इति कथनानन्तरं प्रकृतिलक्षणं किम् इति विचार अवसरे तत्र यत्र चोदकात् अंगानां प्राप्तिः नास्ति सा प्रकृतिः इति प्रकृतेः लक्षणमपि पुनः तत्र निरूपितः वर्तते एवं गृहमेदीयादिष्वपि न चोदकात् अंगप्राप्तिः समानमित्यर्थः यथा चोदकात् अंगानां प्राप्तिः नास्ति तद्वदेव गृहमेदीयेष्वपि न चोदकात् अंगप्राप्तिः शास्त्रात् अंगप्राप्तिः नास्ति अनन्तरं क्लुप्तोपकारैरेव आज्यभागादिभिः निराकाङ्क्ष्यात् क्लुप्तोपकारः कल्प्योपकारः इति उपकारद्वयम् क्लुप्तोपकारः इत्युक्ते प्रकृतौ अंगानां तावत् अनुष्ठानेन कथं भावाकाङ्क्षा यदस्ति आकाङ्क्षायाः तावत् उपकारः तत्र क्लुप्तः क्लुप्तोपकारकत्वम् अतः अत्र क्लुप्तोपकारैरेव आज्यभागादिभिः नैराकाङ्क्ष्यात् कुत्र गृहमेदीये तावत् गृहमेदीय इष्टिः अपि दर्शपूर्णमासेष्टिवत् प्रधानः एव भवति तत्तावत् तत्र अंगानाम् आकाङ्क्षा यथा दर्शपूर्णमासेष्टि मध्ये क्लुप्तैः उपकारैः अंगानाम् आकाङ्क्षा निवारिता अस्ति तद्वत् अत्रापि आज्यभागादीनां विधानात् गृहमेदीयेऽपि आकाङ्क्षा पूर्णा भवति अतः नैराक्ष्यात्
अतः यत्र चोदक प्रवृत्तिः तत्र अनारभ्यादीतानां सन्निवेशः। अतः यत्र चोदका प्रवृत्ति यत्र चोदका प्रवृत्तिः तत्र अनारभ्यादीतानां निवेशः। कदाचित् चोदकात् प्रवृत्तिः भवति चेत् तदा किं भवति? विकृतिः भवति। चोदकात् अप्रवृत्तिः भवति चेत् प्रकृतिः भवति। अतः चोदकात् अप्रवृत्तिः चोदक इत्युक्ते अतिदेशशास्त्रात् अङ्गानां प्राप्तिः यत्र न भवति स एव प्रकृतिः भवति। तत्रैव अस्य निवेशः इति कथनम् उचितम्। अर्थात् पूर्णतायाः तावत् जुह्वङ्गत्वं तथा सिद्ध्यति इति अत्र निर्णयः कृतः अस्ति। किञ्चित् अवगतं वा अथवा मया एव अवगम्यते वा? एवम् अनन्तरं सप्तदश्यम् अन्यत्र उदाहरणम् अन्यदेकं ददाति। किम् उच्यते इत्युक्ते सप्तदु अनारभ्यादीतमपि न प्रकृतौ गच्छति। इदानीम् एतावत् पर्यन्तं किम् उक्तमस्ति? चोदकात् अङ्गप्राप्तिः यत्र न भवति तत्र तावत् तस्य प्रकृतिशब्दप्रयोगः प्रकृतित्वम् अङ्गीकर्तुं शक्यते। तत्र तावत् अस्य तावत् अनारभ्यादीतानां निवेशः भवितुम् अर्हति इति गृहमेदीयस्यापि तावत् उदाहरणं दत्तम्। इदानीम् अन्यः भवति अनारभ्यादीतानामपि न प्रकृतौ गमनं। प्रकृतौ तस्य तावत् विनियोगः अपि कदाचित् कुत्रचित् न भवति। तादृशमपि सन्दर्भम् अत्र विचारार्थं प्रस्तुतमस्ति। कुत्र इत्युक्ते सप्तदश्यन्तु अनारभ्यादीतमपि अनारभ्य पठितत्वेपि प्रकृतौ तस्य निवेशः न भवति। सप्तदशी संख्या 17 संख्यकाः ऋचः ये सन्ति तेषां तावत् प्रकृतौ निवेशः न भवति। किमर्थम् इत्युक्ते कुत्र अस्ति इत्युक्ते एतत् सप्तदशसामिधेनीरनुब्रूयात् सप्तदश सामिधेनीरनुब्रूयात् इत्यादि वाक्येन अग्निसमिन्दनार्थाः मन्त्राः। अग्निसमिन्दनम् इत्युक्ते अग्नेः प्रज्वलनार्थं तत्र मन्त्राणां पाठः भवति। कुत्र भवति इत्युक्ते यज्ञेषु इष्टिषु यागेषु समिन्दनार्थम् अग्निसमृद्धिनिमित्तं ऋचः पठ्यन्ते। तेषां नाम भवति सामिधेनी ऋचः। कति संख्यकाः सन्ति? अत्र 17 संख्यकाः सन्ति। 17 सामिधेनीरनुब्रूयात् इति वाक्यम्। इदानीं 17 सामिधेनीरनुब्रूयात् इति वाक्योक्त अनारभ्य विधिः प्रकृतौ न गच्छति। अनारभ्यादीतानां प्रकृतावेव निवेशः इति कथनानन्तरम् अत्र भवति वा इत्युक्ते अत्र अयं विशेषः अस्ति। कदाचित् अत्र प्रकृतौ न भवति। कुत्र इत्युक्ते तत्रैव पञ्चदश्य अवरोधात् 15 सामिधेनीरनुब्रूयात् इति प्रकृतौ पाठः अस्ति। प्रकृतौ कः पाठः अस्ति? 15 संख्यकाः ऋचः सन्ति। किमर्थम् उपयुज्यते इत्युक्ते अग्निसमिन्दनार्थं। प्रकृतौ विद्यमानस्य तावत् विकृतौ अतिदेशात् आगमनं तु अस्माभिः ज्ञातं। सत्यं। प्रकृतौ 15 सामिधेनीरनुब्रूयात् दर्शपूर्णमासेष्टिः तत्र अस्ति इति अस्माभिः चिन्त्यते चेत् 15 संख्या विशिष्ट ऋचः ये सन्ति सामिधेनी ऋचः अग्निसमिन्दनात्मकाः अग्निसमिन्दनार्थम् उपयुज्यमानाः इति तावत् ऋचः ये सन्ति तेषां तावत् विकृतौ अतिदिश्यते चेत् 15 सामिधेनीरनुब्रूयात् इति उक्तवाक्यानुसारं 15 अतिदेशात् सिद्धिः भवति।
किन्तु सप्तदश सामिधेनीरनुब्रूयात् इति उक्तमस्ति खलु। अनारभ्य विधिः अस्ति, प्रकृतावेव निमेषः इति उक्तमस्ति भवद्भिः। एतत् कथं भवति इति प्रश्नः भवति इदानीं। यतोहि अनारभ्य विधेः प्रकृतिगामित्वं प्रकृतावेव निमेषः इति निर्णयः कृतः, किन्तु एकं स्थानं तत्र प्रदर्शितम्। अत्रैव पंचदश सामिधेनीरनुब्रूयात् इत्यत्र प्रकृतौ पठितस्य तावत् विकृतौ अपि पंचदश सामिधेनीरनुब्रूयात् इत्यनेनैव तावत् अङ्गानां ऋचः प्राप्यन्ते। अतः तत्र सप्तदशत्व निमेषः न भवति। किमर्थम् इत्युक्ते अवरोधात्। पंचदश संख्या प्रकृतौ पठितं, प्रकृतिवत् विकृतिः क्रियते, विकृतौ पंचदशत्व एव आगमिष्यते विनः सप्तदशत्वं कथं भवति। अतः अवरोधः अस्ति। सत्यम्। अवरोधात् प्रकृतेः पंचदश अवरोधात् प्रकृतेः पंचदशस्य तावत् पंचदश संख्या ऋचः तावत् सन्ति इति कृत्वा अवरोधः अस्ति इति कृत्वा अत्र सप्तदशत्वं न सिद्ध्यति। इत्युक्ते प्रकृतावेव पंचदशत्वं विहाय तत्र सप्तदशत्वं तत्र अस्माभिः स्थापनीयं। तद् भवति वा? उपदेशात् प्राप्तिः अस्ति। उपदेशात् प्राप्तस्य पंचदश संख्या विशिष्ट सामिधेनी ऋचः ये सन्ति तान् परित्यज्य तत्र सप्तदश सामिधेनीरनुब्रूयात् इति वाक्यमस्ति। अतः सप्तदशत्वं तत्र स्थापनीयम् इति कर्तुं शक्यते वा इति चेत् नास्ति। यतोहि पंचदश शब्देन तावत् सप्तदशस्य तावत् अवरोधः कृतः अस्ति। अतः प्रकृतौ पंचदशत्वं विहाय सप्तदशत्वं स्थापयामः चेत् न भवति। अवगतं वा? किन्तु अस्य तात्पर्यं कथं? कथम् अस्य विनियोगः तर्हि? सप्तदश सामिधेनीरनुब्रूयात् इति उक्तमस्ति, प्रकृतौ नास्ति इति उच्यते। किं कर्तव्यम् इति चेत् किन्तु विकृतिषु गच्छति। विकृतिषु प्रकृतौ पठितस्य तावत् पंचदशस्य स्थाने सप्तदशस्य तावत् विधानं नास्त्येव। यतोहि पंचदशत्वं साक्षात् तावत् तत्र उपदेशात् प्राप्तमस्ति। प्राप्तं यदस्ति तद्विहाय तस्मिन् स्थाने सप्तदशत्वं स्थापयितुं सामिधेनी ऋक् मंत्राः ये सन्ति तेषां तावत् स्थापनम् अनुचितम्। अतः प्रकृतौ तावत् पंचदश सामिधेनीरनुब्रूयात् इत्यनेन पंचदश संख्या युक्त ऋचः ये सन्ति तैः तावत् विरोधः क्रियते। अतः सप्तदशत्व तावत् संख्या विशिष्ट ऋचः तत्र न भवन्ति। तत्र न भवन्ति चेत् कथं तस्य तात्पर्यं? किमर्थम् एवम् उक्तमस्ति इत्युक्ते विकृतिषु गच्छति, प्रकृतौ नास्ति। प्रकृतितः पंचदश ऋचः एव विकृतौ अपि अतिदिश्यन्ते। किन्तु विकृतौ कुत्र गच्छति इत्युक्ते सर्वत्र न गच्छति। यतोहि सर्वत्र पंचदश ऋचः एव पुनः गच्छन्ति खलु। प्रकृतौ पठितस्य तावत् विकृतौ अतिदेशात् तत्रापि सिद्ध्यति। यत्र यत्र दर्शपूर्णमासी विकृतिः श्रूयते तत्र तत्र सर्वत्र प्रकृतिवत् विकृति कर्तव्या इति शास्त्रानुसारं विकृतौ अपि पंचदशत्व संख्यायाः सिद्धिः भवत्येव। तत् परिहारं कर्तुं न शक्यते। अतः विकृतिषु गच्छति, तत्रापि न सर्वासु गच्छति। अत्र उक्तमस्ति विकृतिषु गच्छति इति तु सत्यं। भवतु सौर्येष्टि अस्ति, सौर्येष्टि मध्ये दर्शपूर्णमासस्य विकृतिः अस्ति, तत्र गच्छतु इति वदामः चेत् तथा नास्ति। तत्रापि सर्वासु विकृतिषु न गच्छति। चोदक प्राप्त पंचदशस्य पादप्रसंगात्। यतोहि चोदक शास्त्रात् अतिदेश शास्त्रात् प्रकृतिवत् विकृति कर्तव्या इति शास्त्रानुसारं तावत् प्रकृतितः विकृतौ पंचदशत्व संख्या सामिधेनी ऋचः आयान्त्येव। तत् तावत् निवारणं कर्तुं न शक्यते। यदि भवद्भिः सर्वासु विकृतिषु गच्छति इति कृत्वा सप्तदश संख्या ऋचः ये सन्ति सामिधेनी ऋचः
तत्र तान् तत्र अस्माभिः स्वीक्रियते चेत् प्रकृतितः पठितस्य पञ्चदशस्य का गतिः? सत्यं वा? अतः तत्र निर्णयं वदन्ति किन्तु प्रत्यक्षश्रुतसप्तदश्यासु मित्रविन्दादिषु गच्छति। मित्रविन्दादि मित्रविन्दा संज्ञक पुनः अन्या इष्टिः एका इष्टिः पूर्वं गृहमेधि इष्टिः आगता स्वतन्त्र इष्टिः इति उक्तम्। एवमेव मित्रविन्दा इष्टिः अस्ति तत्र सप्तदश सामिदेनीरनुब्रूयात् इति यद् उक्तमस्ति वाक्येन सप्तशत्व संख्या विशिष्ट ऋचः ये सन्ति तेषां तावत् तत्र पञ्चदशत्वं न गच्छति तस्मिन् स्थाने विकृतौ अस्य निवेशः भवितुमर्हति। अर्थात् अनारभ्यादीतानां विकृतावेव निवेशः इति निर्णयः आसीत्। इदानीं विकृतावपि एवं रूपेण कदाचित् संदर्भ स्थानं दृष्ट्वा विकृतावपि स्पेशल केस मध्ये एवं रूपेण तत्र निवेशः भवितुम् अर्हति इति एकम् उदाहरणं पुनः दत्तमस्ति। यथाहुः एवञ्च प्रकृतावेतत् पञ्चदश्यं प्रतिष्ठितं विकृतौ च न यत्र अस्ति सप्तदश्या पुनः श्रुतिः। प्रकृतावेतत् पञ्चदश्यं प्रतिष्ठितं प्रकृतितः विकृतौ तावत् प्रकृतौ पञ्चदश्यं यत् प्रतिष्ठितमस्ति उक्तमस्ति तत्र तावत् न निवेशः कस्य सप्तदशस्य। वाक्यद्वयं पञ्चदश सामिदेनीरनुब्रूयात् अद्यद्वाक्यं सप्तदश सामिदेनीरनुब्रूयात्। पञ्चदश सामिदेनीर अनुब्रूयात् इत्यत्र सामिदेनी इति शब्दस्य अर्थः अग्निसमिन्धनार्थाः मन्त्राः मन्त्रविशेषः। कति इत्युक्ते पञ्चदश। अन्यस्मिन् वाक्ये सप्तदश सामिदेनीरनुब्रूयात् इत्यत्र सप्तदश संख्या ऋचः तैः तावत् ऋक्मन्त्रैः अग्निसमिन्धनं कर्तव्यमिति। इदानीं प्रकृतौ पञ्चदश सामिदे अनुब्रूयात् इति उक्तत्वात् प्रकृतौ तावत् एतेषां सप्तदशस्य तावत् निवेशः न भवति विकृतौ भवति। कुत्र इत्युक्ते यत्र सप्तदश निर्देशः अस्ति तदपि कुत्र मित्रविन्दादिषु विकृतौ च यत्र विकृतौ च न यत्र अस्ति सप्तदश्य पुनः श्रुतिः। इदानीं विकृतौ च सप्तदश्य श्रुतिः यत्र साक्षात् श्रुतिवाक्येन प्रत्यक्ष श्रुतिवाक्येन बोधः अस्ति तत्र केवलं तत्रैव अस्य अनुष्ठानं कर्तुं शक्यते। अतः अनारभ्यादीतस्य विकृतौ एवं प्रकारेणापि तत्र प्राप्तिः भवितुम् अर्हति निवेशः भवितुम् अर्हति इति। न च वाक्यवैयर्थ्यम् अनेन तावत् वाक्यस्य वैयर्थ्यं भवति वा इति चेत् तथा नास्ति। अनारभ्यादीतस्यैव सप्तदशस्य मित्रविन्दादि प्रकरणस्थेन वाक्येन उपसंहारात् इत्युक्ते अनारभ्यादीतस्यैव सप्तदश्यस्य मित्रविन्दादि प्रकरणस्थेन मित्रविन्दादि प्रकरणे तावत् तत्र अस्य आवश्यकता अंगस्य तावत् आवश्यकता अस्ति विधानमपि अस्ति। अतः प्रकरणस्थेन वाक्यस्थेन उपसंहारात् मित्रविन्दादि प्रकरणे तावत् इष्टिमध्ये सप्तदशस्य तावत् निवेशात् अस्य वाक्यस्य वैयर्थ्यमपि न भवति। सप्तदश सामिदेनी रनुब्रूयात् इत्यस्य तावत् अनारभ्यादीतस्य वैयर्थ्य प्रसंगः नास्ति सार्थक्यमेव अस्ति। यतोहि तस्य सार्थकं स्थानम् अत्र निर्दिष्टम् अस्ति। विकृतौ अस्य निवेशः कल्पितः अस्ति। उपसंहारो नाम सामान्य प्राप्तस्य विशेषे नियमनम्। इदानीं उपसंहारात् इति वाक्येन उपसंहारात् इति उक्तमस्ति खलु। उपसंहारो नाम सामान्य प्राप्तस्य विशेषे नियमनं। यथाहुः सामान्य विधिः अस्पृष्टः संह्रियेत विशेषतः
सामान्येन कस्य विधिः अस्ति इत्युक्ते अनारभ्य विधिः सामान्य विधिः तस्य तावत् विशेषेण नियमनं क्रियते कुत्र नियमनम् इत्युक्ते मित्रविन्दादिषु अस्य विनियोगः भवतु इति कृत्वा नियमनं क्रियते इति कृत्वा अयं प्रक्रिया तावत् अत्र साधितः अस्ति सामान्येन प्राप्तस्य विशेषे नियमः अस्ति सत्यं वा सामान्यरूपेण इदानीं पञ्चदश्यत्वमेव आगच्छति विकृतौ अपि किन्तु अत्र विशिष्य ओहो एवं नास्ति अत्र मित्रविन्द इष्टि मध्ये सप्तदश सामिधेनिरनुब्रूयात् इति वाक्येन तत्र विशिष्य अस्माभिः तत्र ज्ञातव्यमस्ति पञ्चदशत्वं नागच्छति पञ्चदशत्वं तु सर्वसामान्येन सर्वे अन्येषु तावत् विकृतिषु अन्यासु विकृतिषु तावत् पञ्चदशत्वमेव भवितुमर्हति किन्तु अत्र मित्रविन्द इष्टि मध्ये सप्तदशत्वमेव स्वीक्रियते अतः सामान्य विधिः विधिरस्पष्टः अस्पष्टस् संह्रियेता विशेषतः उपसंहारः क्रियते अनेन अर्थात् मित्रविन्द इष्टि मध्ये सप्तदशत्वं तावत् विशिष्य विधीयते यतोहि प्रत्यक्षश्रुतिश्रवणात् अतः तत्र अनारभ्य विधिः सामान्य विधिः मित्रविन्दादि प्रकरणस्थस्तु विशेष विधिः इत्यास्तां तावत् अवगतं वा इदानीं सामान्य विधिः अनारभ्य विधिः सामान्य विधिः पञ्चदशत्व विधानं भवतु तत्तु सामान्येन विधीयते किन्तु सप्तदशत्वं किमर्थं विधीयते इत्युक्ते मित्रविन्दादि प्रकरणस्थस्तु विशेष विधिः इति अंगीकारेण तावत् तत्र तस्य तावत् वाक्यस्यापि सार्थक्यं तस्य स्थानमपि लब्धम् अनन्तरं तस्य प्रयोजनमपि तत्र प्राप्यते एवं प्रकारेण प्रकृतमनुसरामः तत्सिद्धं वाक्यादङ्गत्वम् अतः वाक्यादङ्गत्वम् इदानीं पूर्णतायाः जिह्वङ्गत्वं सिद्धम् वाक्यात् कस्य अङ्गत्वं सिद्धं पूर्णतायाः जिह्वङ्गत्वं सिद्धम् तत्र आगतं पुनः यस्य पूर्णमयी जुहुर्भवति इति आरम्भः कृतः आसीत् पूर्णता जिह्वोः तावत् तत्र विशेषः इदानीं निरूपितः इदानीं वाक्यस्य प्रकरणादितः प्राबल्य निरूपणं सर्वत्र एवमेव श्रुतिः लिंगम तयोर्मध्ये श्रुते प्राबल्यम अनन्तरं लिंगम वाक्यम तयोर्मध्ये लिंगम प्राबल्यम पूर्व प्राबल्यम उत्तरोत्तर दुर्बलम इति सूत्रमेव विद्यते श्रुतिलिंग वाक्य प्रकरण स्थान समाख्यानां समवाये पारदौर्बल्यम अर्थ विप्रकर्षात् इति जैमिनीयं सूत्रम् अर्थ विप्रकर्षात् प्रयोजनस्य तावत् दूरे विद्यमानत्वात् पूर्वं तावत् झटिति गच्छति प्रवर्तते अतः अनन्तरं विद्यमानं तावत् मन्दगत्या गच्छति इति कृत्वा पूर्वस्यैव प्राबल्यम् अंगीक्रियते अत्रापि श्रुतिलिंग वाक्य प्रकरणयोर्मध्ये वाक्य उदाहरणं पश्यामः तदिदं वाक्यं प्रकरणात् बलीयः प्रकरणम् अपेक्षया बलीयं वाक्यं प्रकरणं हि न साक्षात् विनियोजकं तद्धि आकांक्षारूपं प्रकरणं साक्षात् विनियोजकं न भवति तत्र आकांक्षा अग्रे निरूप्यते प्रकरणस्य लक्षणं निरूप्यते चेत् तत्र ज्ञातं भवति तत्र आकांक्षा अपेक्षते वाक्यद्वयोः गुणगुणिनोः परस्पर आकांक्षा अस्ति चेदेव प्रकरणं भवति एकं प्रकरणमिति वदामः चेत् अंगस्य प्रधान आकांक्षा प्रधानस्य अंगाकांक्षा आकांक्षा द्वयोः तावत् तत्र परस्पर आकांक्षा उभयाकांक्षा इति अग्रे उच्यते आकांक्षा रूपं न च आकांक्षा स्वयं प्रमाणं किन्तु साकांक्षं वाक्यं प्रकरणस्वरूपं दृष्ट्वा भवत्येतादृशी मतिः इदानीं न च आकांक्षा स्वयं प्रमाणम् आकांक्षा एका एव आकांक्षा अस्ति चेत् तेन तावत् प्रकरणमिति न उच्यते आकांक्षा इत्युक्ते द्वयोः अपेक्षा भवति तदा एव आकांक्षा परस्पर आकांक्षा
एकः चेत् कथम् आकांक्षा भवितुमर्हति इति कृत्वा आकांक्षा तत्र द्वयोः अपेक्षते। कस्य इत्युक्ते गुणप्रधानयोः। अतः किन्तु साकांक्षं वाक्यं प्रकरणस्वरूपं दृष्ट्वा भवत्येतादृशी मतिः। अतः प्रकरणं दुर्बलं किमर्थम् इत्युक्ते अस्य का आकांक्षा अस्ति, अस्य का आकांक्षा अस्ति, एतत् सर्वं दृष्ट्वा अनन्तरं विनियोगः अस्माभिः कल्प्यते चेत् तत्पूर्वमेव वाक्यं साक्षात् विनियोगं बोधयति गच्छति। तत्तावत् प्रकरणं प्रथमं द्रष्टव्यम्, अनन्तरम् अस्य का आकांक्षा, अङ्गस्य का आकांक्षा, प्रधानस्य का, एतत् सर्वम् आकांक्षादिकं वाक्येन दृष्ट्वा तत्र ओहो द्वयोर्मध्ये आकांक्षा अस्ति इति अङ्गत्वकल्पनात् पूर्वमेव वाक्यं झटिति विनियोगं बोधयति। अतः एव प्रकरणं दुर्बलम्। उदाहरणं वदति प्रायः, नूनमिदं वाक्यं केनचित् वाक्येन एकवाक्यभूतमिति। तदेव एकं वाक्यम् अन्येन वाक्येन एकवाक्यैकताम् अङ्गीकृत्य तावत् अङ्गाङ्गीभावं बोधनीयं भवति। एकं वाक्य अत्र एकेनैव वाक्येन सिद्ध्यति। वाक्यं वाक्यान्तरं स्वीकृत्य परस्पर एकवाक्यता कल्पनाम् अपेक्षया तत्पूर्वमेव एकेनैव वाक्येन तत्र अङ्गाङ्गीभावः बोधितः भवति। अतः वाक्यमेव प्रबलम् इति कृत्वा ततश्च आकांक्षारूपं प्रकरणं वाक्यस्य वाक्यान्तरैकवाक्यत्वे प्रमाणम्। वाक्यस्य वाक्यांतर एकत्वे प्रमाणम्। वाक्यं वाक्यं मिलित्वा एकवाक्यतां कल्पयित्वा अनन्तरं तत्र विनियोगं कथनापेक्षया अत्र साक्षात् वाक्यमेव किं बोधयति इत्युक्ते अङ्गाङ्गीभावं बोधयति। अतः वाक्यप्रमाणं प्रबलम्। एवञ्च यावत् प्रकरणं वाक्यं कल्पयित्वा विनियोजकं भवति तावत् वाक्यं लिङ्गश्रुति कल्पयित्वा विनियोजकं भवति। इदानीं यावत् प्रकरणं वाक्यं कल्पयित्वा वाक्यं श्रुतिं कल्पयित्वा वाक्यं लिङ्गं कल्पयित्वा लिङ्गं श्रुतिं कल्पयित्वा एवं रूपेण तत्र प्रणाली वर्तते, सरणिः वर्तते। यावत्पर्यन्तं प्रकरणं वाक्यं कल्पयितुम् आगच्छति तत्पूर्वमेव वाक्यं तावत् श्रुतिं कल्पयित्वा विनियोगं बोधयति इति कृत्वा तावत् शीघ्रोपस्थावकत्वं शीघ्रोपकारकत्वं कस्य अस्ति, कस्य प्रमाणस्य अस्ति तस्यैव बलीयस्त्वं। दूरस्थं यदस्ति तदपेक्षया समीपस्थस्यैव समीपे विद्यमानेनैव तत्र अङ्गाङ्गीभावसिद्धिः साक्षात् सिद्ध्यति इति। अतः एवं च यावत् प्रकरणं वाक्यं कल्पयित्वा विनियोजकं भवति तावत् वाक्यं लिङ्गं श्रुतिं कल्पयित्वा विनियोजकं भवति इति प्रकरणं बलीयः। प्रकरणात् वाक्यं बलीयम्। एतत्तु सिद्धम्। श्रुतिलिङ्गयोः श्रुतेः लिङ्गवाक्ययोः लिङ्गस्य वाक्यप्रकरणयोः वाक्यस्य। इदानीम् अत एव उदाहरणं वदति इन्द्राग्नि इदं हविरजुषेताम् अविवृदेतां महो ज्यायो क्राथाम् इति मन्त्रः। इन्द्राग्नि मन्त्रः एतत् दशपूर्णमासप्रकरणे पठितः मन्त्रः अस्ति। अत्र इन्द्राग्नि इदं हविरजुषेताम् अविवृदेतां महो ज्यायो अक्राथा इत्यत्र इन्द्राग्नि पदस्य लिङ्गात् दर्शाङ्गत्वे अत्र इन्द्राग्नि देवताकः इष्टिः केन अनुष्ठीयते इत्युक्ते यः असोमयाजी सोमयागं न कृतवान् सः दर्शपूर्णमासेष्टि मध्ये षड्यागाः भवन्ति। प्रायः ज्ञायते वा दर्शकालिकः पौर्णमासीकालिकः इति। पूर्णमासीकाले 3 यागाः
पौर्णमास्य आरम्भः पूर्णमासी काले त्रयः आग्नेययागः उपांशीयागः अग्निशोमीय पुरोडाशयागः अनन्तरं दर्शकाले पुनः त्रयः आग्नेय ऐन्द्रं दधि ऐन्द्रं पयोय ऐन्द्रं दधि ऐन्द्रं पयो यागः ये तयोः तावत् सान्नाययागः इति नाम्ना अभिधीयते यतोहि तत्र सान्नाय प्रकृतित्वम् अस्ति द्रव्यं दधि पयो पयः द्रव्यम् अस्ति इति कृत्वा सान्नाय विशिष्टयागः इति तत्र तावत् यः असोमयाजिनः सान्नायः नास्ति नासोमयाजी सन्नयेता इति वाक्येन यः सोमयागं न कृतवान् अस्ति सः यदि दर्शपूर्णमासेष्टिम् अनुष्ठानं करोति तेन तावत् सान्नाययागस्य तावत् अनुष्ठानं न कर्तव्यम् अतः ऐन्द्रं दधि ऐन्द्रं पयो यागः तस्य नास्ति तस्मिन् स्थाने इंद्र अग्निदेवताकः अन्यः तावत् इष्टिः विहिता अस्ति पुरोडाश सम्बद्धः इष्टि पुरोडाश द्रव्यकः इदानीम् अत्र विचारः एतत् ज्ञातं वा न सोमयाजी सन्नयेत सोमयाजी सान्नायं कर्तुं शक्नोति यः सोमयागं न कृतवान् दशपूर्णमासेष्टिम् अनुष्ठानं कर्तुम् इच्छति करोति सः तावत् सान्नायस्थाने अन्या इष्टिः विहिता अस्ति इंद्रदेवता इंद्राग्निदेवताकः तत्र लिंगात् दर्शांगत्वे लिंगात् इंद्र अग्नि शब्द सामर्थ्यं लिंगम लिंगेन ज्ञायते इंद्रदेवता अस्ति अग्निदेवता अस्ति इति लिंगात् दर्शांगत्वे सिद्धे इदं हविः इत्यादेरपि तदेकवाक्यत्वात् दर्शांगत्वम् न तु प्रकरणात् दर्शपूर्णमासांगत्वम् इदानीम् इंद्राग्नि इत्यत्र तावत् इंद्रदेवता शब्दसामर्थ्यरूप लिंगात् इंद्रदेवता प्रकाशकत्वम् अत्र सिद्ध्यति इंद्रदेवता कुत्र अस्ति इत्युक्ते दर्श्ये अस्ति अतः अस्य वाक्यस्य तावत् अस्य मन्त्रस्य कुत्र विनियोगः इत्युक्ते दर्शे विनियोगः वाक्यात् न तु प्रकरणात् दर्शपूर्णमास उभयोर्विनियोगः प्रकरणं किं वदति दर्शपूर्णमास प्रकरणं दर्शकाले पूर्णमासी काले च विनियोगः भवति चेत् प्रकरणात् कर्तव्यम् वाक्येन कर्तव्यं चेत् दर्शे एव कर्तव्यं यतोहि तत्र लिंगात् इंद्रदेवता प्रकाशकत्वम् अस्ति इति कृत्वा सामर्थ्यम् अस्ति इति कृत्वा तेन तावत् वाक्येन लिंगं कल्पयित्वा झटिति विनियोगं कल्पयितुं शक्यते प्रकरणात् चेत् पुनः इदं हविरजुष्टाम् इत्यादिकम् अस्ति इति कृत्वा अस्य अपेक्षा अस्ति आकांक्षा अस्ति इत्यादिकं दृष्ट्वा तावत् प्रकरणात् दर्शपूर्णमासयोरुभयोरङ्गत्वं वक्तव्यं भवति अतः एतदपेक्षया अत्र वाक्यं प्रकरणमपेक्षया प्रबलमिति कृत्वा इन्द्राग्नि हविरजुषाम् इत्यत्र तावत् अस्य मन्त्रस्य तावत् दर्शाङ्गत्वमेव न तु प्रकरणात् दर्शपूर्णमास उभयोरङ्गत्वं कारणं वाक्यं तावत् प्रकरणमपेक्षया प्रबलम् वाक्येन तावत् लिंगं कल्पयित्वा शब्दसामर्थ्य लिंगं कल्पयित्वा झटिति विनियोगः भवितुम् अर्हति प्रकरणात् विनियोगस्तु दुर्बलः भवति प्रकरणात् विनियोगं वक्तव्यं चेत् दर्शे पूर्णमास्याम् उभयोः अपि उभयत्रापि तत्र विनियोगं वक्तव्यम् तदपेक्षया एतद् वरम् इति कृत्वा वाक्यं प्रकरणमपेक्षया प्रबलम् इति उदाहरणपूर्वकं दत्तमस्ति इदानीं वाक्यं प्रकरणात् प्रबलम् इति निरूपणानन्तरं प्रकरणस्य विचारः आरब्धः
तर्हि प्रकरणं नाम किम् इत्युक्ते उभयाकाङ्क्षा प्रकरणम्। उभयाकाङ्क्षा इत्युक्ते उभयाकाङ्क्षा इत्युक्ते शेषशेषिणोः गुणप्रधानयोः अंग अंगिनोः उभयं खलु द्वयोः परस्पर आकांक्षा। उभयाकांक्षा आकांक्षा इच्छा इति वक्तुं शक्यते। अस्य अनेन सह आकांक्षा गुणस्य प्रधानेन सह आकांक्षा प्रधानस्य गुणेन सह आकांक्षा उभयाकांक्षा। यथा उदाहरणं वदति यथा प्रयाजादिषु समिदो यजति इति। प्रयाजाः कति प्रयाजाः सन्ति? पञ्चप्रयाजाः। प्राक् अनुष्ठीयन्ते इति प्रयाजाः। दशपूर्णमासेष्ठि मध्ये प्रयाजाः अनुष्ठीयन्ते। समिदो यजति, तनोनपातं यजति, इडो यजति, बर्हिर्यजति, स्वाहाकारं यजति इति तत्र पञ्च संख्यकाः प्रयाजाः श्रूयन्ते। तदेव उक्तं प्रयाजादिषु समिदो यजति एकं दत्तमस्ति, अवशिष्टं तावत् समिदो यजति, तनोनपातं यजति, इडो यजति, बर्हिर्यजति इति स्वाहाकारं यजति इति पञ्चप्रयाजाः। तेषां पाठः तत्र दशपूर्णमासेष्टि मध्ये अस्ति। अत्र हि इष्टविशेषस्य अनिर्देशात् समित्यागेन भावयेत्। इदानीं वाक्यं किमस्ति? समिदो यजति अथवा तनोनपातं यजति। अत्र समित् सम्यकः यागः तावदेव अस्ति। फलं किमपि न उक्तं। फलमस्ति वा? फलबोधकं वाक्यं तत्र नास्ति। फलबोधः नास्ति। इष्टविशेषस्य अनिर्देशात् न निर्देशात्। समित्यागेन किं भावयेत् इति आकांक्षा अस्ति तस्य। अरे किं कर्तव्यं? वाक्यं समिदो यजति इति अस्ति चेत् फलं तावत् न उक्तमस्ति चेत् मया किं कर्तव्यं? मम कार्यं किम् इति तदेव आकांक्षाद्वयमिति उक्तमस्ति खलु। तत्र मनसि संस्थाप्य चिन्तनीयं। का आकांक्षा? एका आकांक्षा गुणस्य भवति, एका आकांक्षा प्रधानस्य भवति। द्वयोः उभयोः आकांक्षा एव प्रकरणमिति उच्यते इति कृत्वा मनसि स्थापनीयम्। अत्र हि इष्टविशेषस्य अनिर्देशात् समित्यागेन भावयेत्। समिदो यजति इत्यत्र समित्यागेन भावयेत्। किं भावयेत् इति आकांक्षा। समित्यागेन किं भावयेत्? फलमस्ति चेत् चिन्ता नासीत्। समित्यागेन इष्टं भावयेत्, स्वर्गं भावयेत् इति। किन्तु तन्निर्देशः नास्ति। इष्टविशेषस्य अनिर्देशात् आकांक्षा तथैव तत्र अस्ति। समिदो यजति इत्यत्र। एवमेव प्रयाजादिषु दर्शपूर्णमासवाक्येपि दर्शपूर्णमासाभ्यां स्वर्गं भावयेत्। अत्रापि दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र दर्शपूर्णमासाभ्यां कथं स्वर्गं भावयेत् इति आकांक्षा अस्ति। केवल वाक्यश्रवणेनैव स्वर्गं मिलति वा? नास्ति। कथम् इति प्रश्नः। अतः दर्शपूर्णमासवाक्येपि दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् कथम् इति उपकारकाकांक्षा अस्ति। एकत्र उपकार्याकांक्षा अस्ति। तत्र समित्यागेन किं भावयेत् इति उपकार्याकांक्षा। मम कः उपयोगः? किमर्थम्? अस्य अनुष्ठानं किमर्थम् इति। अस्य तावत् कथं भावाकांक्षा।
इत्युक्ते उपकारकाकाङ्क्षा अस्ति। कथं स्वर्गं भावयेत्, दशपूर्णमासाभ्यां कथं स्वर्गं भावयेत् इति आकाङ्क्षा अस्ति। अतः उभयाकाङ्क्षया प्रयाजादीनां दर्शपूर्णमासाङ्गत्वं सिद्ध्यति। प्रयाजादीनां किं भावयेत् इति उपकार्याकाङ्क्षा अस्ति। दर्शपूर्णमासयोः तावत् कथं स्वर्गं भावयेत् इति उपकारकाकाङ्क्षा अस्ति। अतः किं भावयेत्, कथं भावयेत्, उपकार्य उपकारक। उपकार्याकाङ्क्षा कुत्र अस्ति? समिद्यागेन किं भावयेत् इत्यत्र। उपकारकाकाङ्क्षा कुत्र अस्ति? दर्शपूर्णमासाभ्यां कथं स्वर्गं भावयेत् इति। अतः अत्र आकाङ्क्षाद्वयं लब्धं खलु। अतः उभयाकाङ्क्षा इति उक्तम्। अङ्गस्य प्रधानाकाङ्क्षा, प्रधानस्य अङ्गाकाङ्क्षा। अत्र समित् यागेन किं भावयेत् इत्याकाङ्क्षा। अनन्तरं दर्शपूर्णमासाभ्यां कथं भावयेत्, कथं स्वर्गं भावयेत् इति आकाङ्क्षा। अतः उभयाकाङ्क्षा एकस्मिन्नेव इष्टिमध्ये, दर्शपूर्णमासे इष्टि उदाहरणं दत्तमस्ति। दर्शपूर्णमासेष्टिमध्ये एवम् अङ्गप्रदानयोः परस्पर आकाङ्क्षा अस्ति इति कृत्वा प्रयाजादीनां दर्शपूर्णमासाङ्गत्वम् इति निर्णयः कृतः अस्ति। नष्टाश्वदग्धरथन्यायः इत्यपि कदाचित् कुत्रापि दृष्टः। एकस्य अश्वः नष्टः, एकस्य रथः नष्टः, रथस्य नाशः जातः एकस्य एकत्र, अन्यस्य तावत् अश्वः नष्टः जातः। तदा किं करोति? रथम् अत्र, अनन्तरम् अश्वः तत्र, द्वयोः मेलनेन किं भवति? गच्छति अग्रे रथं। नष्टाश्व दग्धरथ, रथं तावत् दग्धम्, अश्वः नष्टः। अत्रापि तथैव, यतोहि उपकार्याकाङ्क्षा एकत्र अस्ति, उपकारकत्वं नास्ति। किं कर्तव्यमिति न लब्धम्। अन्यस्य कथं कर्तव्यं? दर्शपूर्णमासयोः तावत् स्वर्गं कथम् इति आकाङ्क्षा अस्ति। परस्पर आकाङ्क्षा तत्र आकाङ्क्षा द्वयोः तावत् तत्र प्राप्तिः अस्ति। उपकार्याकाङ्क्षा, उपकारकाकाङ्क्षा, आकाङ्क्षा द्वयोः मेलनेन परस्पर आकाङ्क्षा अस्ति इति कृत्वा उभयाकाङ्क्षारूप प्रकरणं तत्र प्रयाजादीनां दर्शपूर्णमासाङ्गत्वनिरूपणे सहायकं भवति। अतः अत्र प्रकरणात् प्रयाजादीनां दर्शपूर्णमासाङ्गत्वम् इति निर्णयः कृतः अस्ति। इदानीम् आक्षेपः क्रियते, ननु यदि प्रयाजादिवाक्ये इष्टविशेषो न श्रूयते तर्हि विश्वजित् न्यायेन स्वर्गः फलं कल्प्यताम्। ओहो, भवन्तः वदन्ति समित्यागेन किं भावयेत् इत्यत्र इष्टविशेषस्य अनिर्देशात् किं भावयेत् इत्याकाङ्क्षा अस्ति इति उक्तमस्ति। अस्तु, इष्टविशेषस्य अनिर्देशात् किं भावयेत् इति आकाङ्क्षां कल्पनम् अपेक्षया स्वर्गः, स्वर्गरूपं फलं कल्पयतु। विश्वजित् न्यायः अस्ति खलु। समित्यागेन स्वर्गं भावयेत् इति कथयतु। विश्वजित् न्यायः जानाति वा? पूर्वम् आगतः वा? विश्वजित् विश्वजिता यजेत इत्यत्र विश्वजित् यागः वर्तते। तत्र फलं न उक्तं, निर्दिष्टं। यथा अत्र समिदो यजति इतिवत् फलनिर्देशः नास्ति। तर्हि किं फलं कल्पनीयम् इत्यत्र फलानि बहूनि सन्ति। पशुफलं, पुत्रफलम्, एवं प्रकारेण फलानां कल्पनं कर्तुं शक्यते। किन्तु तथा भवति वा इति तदर्थम् अधिकरणानि अपि सन्ति। पृथक् पृथक् रूपेण तत्र फलकल्पनार्थं विश्वजित् यागे फलकल्पनं कर्तुम् अधिकरणानाम् एका पेटिका एव अस्ति। अर्थात् अधिकरणसरणिः विद्यते।
अंततो गत्वा तैः किं फलं कल्पितम् इत्युक्ते स्वर्गरूपं फलं कल्पितमस्ति। किमर्थं स्वर्गरूपं फलं कल्पितं? पशुपुत्रादिकं किमर्थं न कल्पितम् इत्युक्ते पशु पुत्र इत्यादि इत्यादीनि फलानि केषा सर्वे न वाञ्छन्ति खलु। मम तु पुत्रस्य इच्छा अस्ति, अन्यस्य तावत् अन्य इच्छा भवति, अन्यस्य अन्य इच्छा भवति। एवं प्रकारेण मतिः भिन्ना एव फलविषये। अतः सर्वेषां फलानां कल्पनम् अपेक्षया सस्वर्गः स्यात् सर्वान् प्रति अविशिष्टत्वात् इति कृत्वा स्वर्गरूपं फलं कल्प्यते चेत् किं भवति? सर्वैः अङ्गीक्रियते। मम स्वर्गः मास्तु इति वदति वा? अतः यस्य तावत् येन यस्य कल्पनेन तावत् सर्वेषामपि तत्र सहमतं भवति, तादृशं फलं कल्पनीयम् इति कृत्वा स्वर्गरूपं फलं विश्वजित् यज्ञे कल्पितमस्ति। नो चेत् तत्र स्वार्थं भवति। प्रकारान्तरेण फलं कल्प्यते चेत्, पुत्रं वा भूमिं वा पशुं वा इत्यादिकं कल्प्यते चेत् तत्र एण्ड्लेस् एण्ड् एव नास्ति फलविषये जनानाम्। अतः स्वर्गरूपफलं कल्प्यते चेत् सर्वे सहमतं तत्र प्रकटयन्ति। सर्वेषां कृतेपि स्वर्गः अपेक्षितः एव अस्ति इति कृत्वा। अतः अत्रापि किं वदन्ति इत्युक्ते, अस्तु इदानीं विश्वजित्न्यायानुसारम् अत्रापि समिद्यागेन किं भावेत् इत्यत्र स्वर्गरूपं फलं कल्प्यते चेत् का हानि? तदेव कल्पयन्तु। आकांक्षा न भवति खलु, निराकांक्षा भवति। किं भावेत् इति आकांक्षा न भवति प्रयाजादीनाम् इति। अत्र प्रयाजादिवाक्ये इष्टविशेषो न श्रूयते, तर्हि विश्वजित्न्यायेन स्वर्गः फलं कल्प्यताम्। विश्वजित्न्यायानुसारं स्वर्गरूपं फलं कल्पनं करोतु। विश्वजित् अधिकरणे हि विश्वजिता यजेता इत्यत्र फलस्य अश्रवणात्, तदेव मया उक्तं, फलस्य तावत् अश्रवणात् फलमन्तरेण च विधिश्रुतेः उपपत्तेः अवश्यं फले अनुपपत्तेः विधिश्रुतेः श्रुतेरनुपपत्तेः अवश्यं फले कल्पयितव्ये सर्व अभिलषितत्वेन स्वर्गः फलम् इत्युक्तम्। इदानीं फलं नास्ति इति कृत्वा फलस्य कल्पनं तु कर्तव्यमेव अस्ति। कीदृशं फलम् इति चिन्तायां तत्र फलस्य अश्रवणात् फलमन्तरेण च विधिश्रुतेः फलं विना तावत् श्रुतेः विधिश्रुतेः विश्वजिता यजेता इत्यस्य विश्वजित् यागेन किं भावेत् इति आकांक्षा न शान्ता भवति। यतोहि तत्र तावत् विधेः तावत् अनर्थकत्वं भवति, विधिश्रुतेः अनुपपत्तिः भवति, उपपत्तिः न भवति इति कृत्वा अवश्यं फले कल्पयितव्ये। अवश्यं फलं कल्पयति चेत् कल्पनमेव कर्तव्यम् इति चिन्त्यते चेत् किं कीदृशं फलम् इत्युक्ते सर्व अभिलषितत्वेन स्वर्गः फलम् इत्युक्तम्। तत्र अन्येषां तावदपि चिन्तापि न भवति। कीदृशं फलं कल्प्यते? अविरोधेन, सर्वेषां तावत् अविरोधः यत्र भवति तादृशं फलं तावत् कल्पितं भवति। स्वर्गः स्यात् सर्वान् प्रति अविशिष्टत्वात् इति सूत्रम्। अनेन तावत् स्वर्गरूपं फलं सर्वेषां तावत् विशिष्य सर्वे इच्छन्ति इत्यतः सर्वेषां तावत् स्वर्गविषये कदापि क्षीणः न भवति इति कृत्वा स्वर्गं सर्वे इच्छन्ति इति कृत्वा स्वर्गरूपफलमेव तत्र कल्पितमस्ति फलान्तराणाम् अपेक्षया। अतः अत्रापि विश्वजिज्ञानं समिद्यागेन किं भावेत् इति उपकार्याकांक्षायां स्वर्गरूपं फलं कल्पनं करोति चेत् आकांक्षा न भवति खलु इति आरम्भः आक्षेपः कृतः अस्ति। अतः अथवा अन्यदपि उक्तम्, इतोपि अवकाशः दत्तः फलकल्पनार्थम् एकं तु विश्वजिज्ञायः, विश्वजिज्ञायानुसारं स्वर्गरूपं फलम्। अथवा अन्यदपि प्रकारान्तरं वदति, कुत्र इत्युक्ते रात्रिसत्रं न्यायेन।
रात्रिसत्रन्यायः चतुर्थाध्याये आगमिष्यति, तृतीयपादे। एतत् सर्वं मीमांसाशास्त्रे तावत् 12 अध्यायेषु तत्र तत्र न्यायाः ये सन्ति तेषां सर्वेषां तत्र समाहारः अत्र आनयनं कृतमस्ति। अतः एव न्यायप्रकाशग्रन्थः विशिष्टः। अन्यत्र एवं प्रकारेण अध्ययनं कुत्रापि प्रकरणग्रन्थे नास्ति। अत्र पश्यतु, एकस्य विचारः अन्यदेकम् आनीय तत्र विचारम् उपस्थापयति। अत्र रात्रिसत्रन्यायः अन्यः, अर्थात् विश्वजित्यागस्य किं फलम् इत्युक्ते स्वर्गरूपं फलम्। कदाचित् परीक्षादिकमपि पृच्छेयुः। अतः अनन्तरं रात्रिसत्रन्यायः तत्र किमस्ति, आर्थवादिकं फलं कल्प्यताम्। अस्तु, विश्वजित्न्यायानुसारं स्वर्गरूपं फलं कल्पयति चेत् चिन्ता नास्ति, कल्पयन्तु। यथा कथञ्चित् आकाङ्क्षा उपशमनम् अत्र कर्तव्यम् इति आक्षेपः। किं भावेत् इत्याकाङ्क्षा मास्तु, आकाङ्क्षा नास्ति, फलं नास्ति इति कृत्वा खलु भवद्भिः किं भावेत् इत्यत्र आकाङ्क्षा अस्ति इति उच्यते। तर्हि फलं कल्प्यताम्। कथं? विश्वजित्न्यायेन कल्प्यताम्। यदि तदपि न इच्छति वा, मास्तु, रात्रिसत्रन्यायेन कल्प्यतु। रात्रिसत्रन्याये किं वदति इत्युक्ते, रात्रिसत्राधिकरणे हि प्रतितिष्ठन्ति हवै य एता रात्रिरुपयन्ति इत्यत्र विद्युद्देशे फल अश्रवणात् फलमन्तरेण च विधिश्रुतेः अनुपपत्तेः अवश्यं फले कल्पयितव्ये आर्तवादिकं प्रतिष्ठाख्यं फलम् इत्युक्तम्। इदानीं रात्रिसत्रन्यायः तत्र प्रतितिष्ठन्ति हवै य एता रात्रिरुपयन्ति इत्यत्र रात्रिरुपयन्ति इत्यत्र वाक्यं पश्यामः। अत्र अर्थवादवाक्यम् एतत्। अतः आर्तवादिकं फलम् इति वदन्ति आरम्भे। पूर्वं तु सस्वर्गस्य सर्वान् प्रतिविष्टत्वात् इत्यत्र साक्षात् विधायकम् अस्ति, सूत्रेण तावत् विहितम् उक्तम् अस्ति, स्वर्गरूपं फलं कल्प्यताम्। यदि तन्न इच्छति कदाचित् इति चिन्तायां रात्रिसत्रन्यायः अस्ति, तत्र प्रतिष्ठारूपं फलम् अस्ति। वाक्यं प्रतितिष्ठन्ति हवै य एता रात्रिरुपयन्ति इत्यनेन तावत् अर्थवादिकम्, अर्थवादवाक्यम् एतत्। अनेन तावत् अर्थवाद प्रतिष्ठाख्यं फलम् अर्थवादिकं यदस्ति तस्य कल्पनं कर्तुं शक्यते। विद्युद्देशे फल अश्रवणात् फलमन्तरेण च विधिश्रुतेः अनुपपत्तेः, फलश्रुतिं विना उक्तस्य तावत् वाक्यस्य अनुपपत्तिः भवति इति कृत्वा तत्र अवश्यं फलं कल्पनीयम् अस्ति इति चेत् एकं तावत् पूर्वोक्तप्रकारेण विश्वजित्न्यायानुसारं स्वर्गरूपं फलं कल्पनं करोतु, अथवा रात्रिसत्राधिकरणन्यायेन रात्रिसत्राधिकरणे किमुक्तं फलम् इत्युक्ते प्रतितिष्ठन्ति हवै य एता रात्रिरुपयन्ति इति वाक्येन अर्थवादवाक्येन उक्तमस्ति चेदपि यतोहि अर्थवादवाक्यं विधिवाक्यम् अपेक्षया दुर्बलं, तथापि अवकाशः दत्तः, प्रतिष्ठारूपं फलं कल्प्यताम्। कल्पयितव्ये आर्तवादिकं प्रतिष्ठाख्यं फलम् इति उक्तम्। अर्थात् इदानीं उद्देश्यं किम् इत्युक्ते समित्यागेन किं भावेत् इत्यत्र आकाङ्क्षा नास्ति, एका आकाङ्क्षा अस्ति, भाव्याकाङ्क्षा अस्ति, अर्थात् उपकार्याकाङ्क्षा अस्ति। तस्य तावत् निवारणं कर्तुं न शक्यते इति कृत्वा दर्शपूर्णमासे यागेन सह सम्बन्धम् अस्माभिः परस्पर आकाङ्क्षाद्वारा प्रकरणं कल्पितमस्ति। एतत् सर्वं मास्तु, फलं तावत् अनेन कल्प्यते चेत् तत्र आकाङ्क्षा न भवति खलु इति आरम्भः कृतः, आक्षेपः कृतः। एकं यथा विश्वजित् न्यायानुसारं स्वर्गम् अथवा रात्रिसत्र न्यायानुसारं प्रतिष्ठा अर्थवादिकं फलमस्ति चेदपि चिन्ता नास्ति, प्रतिष्ठाख्यं फलं कल्पनं करोतु। अनेन भवताम् आकाङ्क्षा अर्थात् समित्यागेन भावेत् इत्यत्र आकाङ्क्षा शान्ता भवति इति एतेषाम् आक्षेपः, तत्र विचारः।
विश्वजित न्याय विश्वजित अधिकरण न्यायेन अनुपस्थित स्वर्गकल्पने तस्य प्रकृत संबंध कल्पने गौरवात् अर्थवादोपस्थितस्यैव फलत्वकल्पने लाघवात् अस्तु किमर्थं वदन्ति एवं रूपेण इत्युक्ते आर्तवादिकं फलं कल्प्यताम् इति किमर्थं वदन्ति इत्युक्ते विश्वजित न्यायेन विश्वजित अधिकरण न्यायेन अनुपस्थितस्य स्वर्गस्य कल्पने स्वर्गः कः जानाति कुत्र अस्ति इति किमर्थं स्वर्गरूपं फलं तत्तु अदृष्टमस्ति तस्य कल्पनम् अपेक्षया उपस्थितस्य कस्य कल्पने तस्य प्रकृत संबंध कल्पने गौरवात् आर्तवादोपस्थितस्यैव प्रकृत फलत्व कल्पने लाघवात् ज्ञातं वा आर्तवादिक फलं लाघवं भवति विश्वजित न्यायेन उक्तं स्वर्गरूपं फलम् अदृष्टं केनापि न दृष्टं तादृशम् अप्रत्यक्षभूतं यदस्ति तदपेक्षया अनेन अर्थवादिक फलं किमस्ति तत्तु साक्षात् तत्र प्रकृतफलत्वकल्पने लाघवं भवति इति कृत्वा भवद्भिः प्रतिष्ठाख्यं फलं किमस्ति तस्य कल्पनं करोतु इत्यपि अवकाशः प्रदत्तः फलकल्पनार्थं तदुक्तं फलमात्रेयो निर्देशाद् अश्रुतौ हि अनुमानं स्यात् अत्र आत्रेय इति ऋषिविशेषः ऋषयः सन्ति इति सूचितः अस्ति फलमात्रेयो निर्देशाद् अश्रुतौ अश्रुतौ इत्युक्ते न श्रुतौ अनिर्दे फलनिर्देशः यत्र नास्ति तत्र अनुमानं स्यात् यदि फलं श्रुतमस्ति चेत् चिन्ता नासीत् यदि श्रुतः फलं न श्रूयते तत्र तावत् अश्रुतौ फलम् अनुमीयते इति फलस्य तावत् अनुमानेन कल्पयितुं शक्यते लाघवात् अत्र कल्पनं करोतु रात्रिसत्रन्यायेन इति एवं प्रकारेण आरम्भः अर्थात् किं भावेति इत्यत्र आकाङ्क्षां पूरयितुम् एवं रूपेण अवकाशः वाक्यान्तरेण प्रदत्तः अस्ति तस्मात् विश्वजित न्यायेन रात्रिसत्रन्यायेन वा स्वतन्त्रफलार्थत्वे संभवति किमिति दर्शपूर्णमासाङ्गत्वं स्वीक्रियते इति चेत् इदानीं तस्मात् एतस्मात् कारणात् विश्वजित न्यायेन अथवा रात्रिसत्रन्यायेन वा स्वतन्त्रफलार्थत्वे संभवति स्वतन्त्रफलार्थत्वं सिद्धे स्वतन्त्रफलार्थत्वं सिद्धं भवति खलु अतः किं पुनः दर्शपूर्णमासाङ्गत्वं फलार्थं किमर्थम् इति अत्र पृष्टम् अतः किं क्रियते अत्र दर्शपूर्णमासाङ्गत्वं प्रयाजादीनां किमर्थं विधानं क्रियते फलार्थं फलम् अनुक्तमस्ति चेत् फलं निर्देशः नास्ति चेत् केन केनापि रात्रिसत्रन्यायेन वा विश्वजित न्यायेन वा फलस्य कल्पनं कर्तुं शक्यते खलु अतः आकाङ्क्षायाः उपशमनं भवति तादृशी आकाङ्क्षा न भवति भवद्भिः प्रकरणात् दर्शपूर्णमासाङ्गत्वम् इति किमर्थं तत्र कथनीयं वक्तव्यम् इति अत्र एवं प्रकारेण उच्यते चेत् मयिवम् भवद्भिः उक्तप्रकारेण फलस्य कल्पनं कर्तुं न शक्यते न क्रियते स्वतन्त्रफलार्थत्वम् इति यदुक्तमस्ति तन्न संभवति किमर्थं स्वतन्त्रफलार्थत्वे अन्यतराकाङ्क्षया सम्बन्धः स्यात् स्वतन्त्रफलार्थत्वं भवद्भिः कल्प्यते चेत् समिद्यागस्य स्वतन्त्रफलार्थत्वं भवद्भिः कल्प्यते चेत् किं भवति अन्यतराकाङ्क्षा स्थानरूपप्रमाणेन अङ्गत्वं वक्तव्यं भवति स्थानम् अग्रे आगच्छति प्रकरणानन्तरम् इत्थं वा स्थानप्रमाणम् अग्रे अन्यतराकाङ्क्षारूप स्वतन्त्रफलार्थत्वे अन्यतराकाङ्क्षया सम्बन्धः स्यात्
अन्यतर आकांक्षया अन्यतर आकांक्षा विधानं स्थान प्रमाणेन भवति न तु प्रकरण प्रमाणेन नहि अत्र फलस्य साधनाकांक्षा अस्ति फलस्य तावत् साधनं न अपेक्षते स्वर्गादिकं फलं तस्य तावत् साधनस्य अपेक्षा न भवति इत्युक्ते साधनम् इत्युक्ते यागादि तस्य अपेक्षा अत्र न भवति अनन्तरं श्रूयमाणं हि फलं साधनम् आकाङ्क्षति श्रूयमाणं हि फलं साधनम् आकाङ्क्षति फलं तावत् साधनस्य आकाङ्क्षां करोति केन भावयेत् यागेन भावयेत् किं भावयेत् स्वर्गं भावयेत् साध्य आकांक्षा साधनाकांक्षा इति आकांक्षाद्वयम् इति कर्तव्यताकांक्षा तु कथं भावयेत् इत्यनेन भवति अत्र नहि अत्र फलस्य साधनाकांक्षा अस्ति श्रूयमाणं हि फलं साधनम् आकाङ्क्षति फलम् अस्ति चेत् फलस्य साधनम् अपेक्षते श्रूयमाणं हि फलं श्रूयमाणं फलं किमस्ति तस्य तावत् साधनत्वं यज्ञं वा कृतं वा विना फलं न सिद्ध्यति अतः साधनस्य आकाङ्क्षा अवश्यं भवति फलं केन आगतम् सत्यं वा फलस्य साधनाकाङ्क्षा नास्ति नहि अत्र फलस्य साधनाकाङ्क्षा अस्ति श्रूयमाणं हि फलं साधनम् आकाङ्क्षते न च अत्र तत् श्रूयते तादृशम् अत्र वाक्यं किमपि न श्रूयते समिद्यागेन भावयेत् समिद्यागेन किं भावयेत् इत्यत्र तादृशं तावत् साध्य साधनरूप सम्बन्धः न श्रूयते तादृशः न श्रूयते फलस्य तावत् साधनाकाङ्क्षा एवं साधनस्य तावत् फलाकाङ्क्षा इति आकाङ्क्षायाः तावत् श्रवणं नास्ति एवञ्च फलस्य आकाङ्क्षा अभावात् केवलं किं भावयेत् इति प्रयाजानां भाव्याकाङ्क्षैव स्वतन्त्रफलार्थत्वं स्यात् एवञ्च फलस्य आकाङ्क्षा अभावात् फलस्य आकाङ्क्षा अभावात् केवलं किं भावयेत् इति प्रयाजानां भाव्याकाङ्क्षैव स्वतन्त्रफलार्थत्वं स्यात् स्वतन्त्रफलार्थत्वं यदि भवद्भिः उच्यते चेत् प्रयाजादीनां किं भावयेत् इति केवलं भाव्याकाङ्क्षैव स्यात् अन्यतराकाङ्क्षारूप प्रमाणेन यदि भवद्भिः उच्यते चेत् फलस्य तावत् आकाङ्क्षा अभावात् केवलं किं भावयेत् इति प्रयाजानां भाव्याकाङ्क्षैव स्वतन्त्रफलार्थत्वं स्यात् स्वतन्त्रफलार्थत्वम् अस्माभिः उच्यते चेत् प्रयाजादीनां किं भावयेत् इत्याकाङ्क्षा एव स्यात् किन्तु फलस्य तावत् साधनाकाङ्क्षा न भवति अन्यतराकाङ्क्षारूप स्वतन्त्रफलार्थत्व फलार्थत्वं स्थानप्रमाणेन वक्तव्यं भवति इत्यपि एकः दोषः अनन्तरम् एवं किं भावयेत् इत्याकाङ्क्षा मात्रमेव तत्र सिद्ध्यति अतः एवं रूपेण तावत् स्थानरूपप्रमाणेन स्वतन्त्रफलार्थत्वं कल्पनं न उचितम् इत्यर्थः दर्शपूर्णमासार्थत्वे इदानीं पश्यन्तु दर्शपूर्णमासार्थत्वम् इति वदामः चेत् उभयाकाङ्क्षा प्रमाणं भवति अन्यतर आकाङ्क्षा कथने एव एवं भवति किं भवति केवलं किं भावयेत् समिद्यागेन किं भावयेत् इति आकाङ्क्षा मात्रं तिष्ठति अन्यतर आकाङ्क्षारूपप्रमाणेन उच्यते चेत् यदि प्रकरणप्रमाणेन उच्यते चेत् तदा किं भवति दर्शपूर्णमासार्थत्वम् इति उच्यते चेत् दर्शपूर्णमासयागसम्बद्धं फलम् उच्यते चेत् दर्शपूर्णमासयागेन स्वर्गं भावयेत् इत्यत्र प्रयाजादिभिः उपकृतैः अङ्गैः दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इति वाक्यार्थम् अस्माभिः उच्यते तत्र तावत् दर्शपूर्णमासार्थत्वं प्रयाजानाम् उच्यते चेत् उभयाकाङ्क्षा सिद्ध्यति
उभयाकांक्षा इत्युक्ते प्रयाजादीनां प्रधानाकांक्षा दर्शपूर्णमास यागाकांक्षा दर्शपूर्णमासयोः अपि कथं भावाकांक्षा समिदादि किमस्ति पंचप्रयाजैः उपकृतैः दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इति परस्पर आकांक्षा अंगस्य प्रधानाकांक्षा प्रधानस्य अंगाकांक्षा परस्पर आकांक्षा सिद्ध्यति तत्तु प्रकरण प्रमाणेनैव सिद्ध्यति अन्यतराकांक्षायां केवलं किं भावयति इत्याकांक्षा सिद्ध्येत अतः अन्यतराकांक्षा रूपं स्वतन्त्रफलार्थत्वम् इत्यङ्गीकारे सः दोषः भवति उचितमपि नास्ति इति कृत्वा अत्र विद्यमाने प्रकरणे एव विद्यमानमस्ति प्रधानम् अधिकारवाक्यमस्ति दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति तत्र दर्शपूर्णमासाभ्यां कथं स्वर्गं भावयति इति आकांक्षा अस्ति अनन्तरं प्रयाजादयः तत्रैव पठिताः सन्ति अतः प्रयाजादिनापि किं भावेत् उपकार्यं मम कः उपयोगः किं कर्तव्यमिति आकांक्षा अस्ति इति कृत्वा परस्पर आकांक्षारूपप्रमाणेन तत्र उभयाकांक्षारूपप्रमाणेन दर्शपूर्णमासाङ्गत्वम् इति उच्यते दर्शपूर्णमासार्थत्वे तु उभयाकांक्षा प्रमाणं भवति अन्यतराकांक्षा इत्यत्र एका एव आकांक्षा भवति एकाकांक्षाम् अपेक्षया उभयाकांक्षारूपं प्रमाणम् अत्र स्वीक्रियते प्रयाजानां भाव्याकांक्षया इतरत्र च कथं भावाकांक्षायाः सत्त्वात् तदेव उक्तं प्रयाजादीनां भाव्याकांक्षा अस्ति उपकार्याकांक्षा अस्ति किं भावयेत् इत्याकांक्षा अस्ति इतरत्र दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इत्यत्र दर्शपूर्णमासाभ्यां कथं स्वर्गं भावयेत् कथं भावाकांक्षा अस्ति इति कृत्वा उभयाकांक्षारूपं प्रकरणम् अन्य उभयाकांक्षारूप प्रकरणं प्रमाणम् अत्र भवति प्रकरणप्रमाणेन प्रयाजादीनां कस्याङ्गत्वं दर्शपूर्णमासाङ्गत्वम् कारणम् आकांक्षा उभयाकांक्षा अस्ति इत्यतः कथम् आकांक्षा अस्ति इत्युक्ते समिद्यागेन पञ्चप्रयाजानां किं भावेत् इति आकांक्षा अस्ति दर्शपूर्णमासयोः तावत् कथं भावयेत् इत्याकांक्षा अस्ति अतः उपकार्य उपकारकाकांक्षा विद्यमानत्वात् तत्र प्रकरणात् अङ्गत्वं प्रयाजादीनां दर्शपूर्णमासाङ्गत्वम् इति निर्णयः कृतः अस्ति अन्यतर आकांक्षाश्च उभयाकांक्षा अन्यतर आकांक्षाम् अपेक्षया उभयाकांक्षा बलीयसी वर्तते अन्यतर आकांक्षा एव अन्यतर आकांक्षारूप प्रमाणं यदस्ति स्थानं तस्य अपेक्षया उभयाकांक्षारूपं प्रमाणं यदस्ति प्रकरणं तस्यैव तावत् बलवत्वम् अस्ति तस्यैव बलीयत्वम् इति अतः प्रकरणादेव विनियोगः अत्र कल्पितः अस्ति ततश्च दर्शपूर्णमासार्थत्वमेव युक्तं न स्वतन्त्रफलार्थत्वं न स्वतन्त्रफलार्थत्वं दर्शपूर्णमासार्थत्वं प्रयाजादीनां भवतु इति निर्णयः कृतः तदुक्तं द्रव्यसंस्कारकर्मसु परार्थत्वात् फलश्रुतिः अर्थवादः स्यात् इदानीं द्रव्ये वा संस्कारे वा कर्मसु तत्र फलश्रवणं श्रूयते यथा तत्र इदानीं यस्य पर्णमयी जुहुर्भवति इत्यत्र वाक्यनिरूपणं कृतमस्ति पर्णतायाः जिह्वङ्गत्वम् इति एवमेव स्थानानि अत्र प्रदर्शितानि सन्ति द्रव्ये संस्कारे अथवा कर्मणि कुत्रापि फलश्रवणं यथा रात्रिसत्रन्यायः इदानीं प्रतितिष्ठन्ति हवै रात्रिरूपयन्ति इत्यत्र यथा फलश्रवणं भवति सः अर्थवादः इति द्रव्यगुणसंस्कारसु द्रव्यसंस्कारकर्मसु परार्थत्वात् फलश्रुतिः अर्थवादः स्यात् इति अत्र द्रव्यफलश्रुतिः कुत्र इत्युक्ते यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इदानीमेव वाक्यविचारावसरे यस्य पर्णमयी जुहुर्भवति इत्यत्र विचारः कृतः अस्ति पूर्णतायाः जिह्वङ्गत्वं निरूपितं तत्र तावत् द्रव्ये तावत् फलश्रुतिः कः तत्र किं फलं श्रुतमस्ति इत्युक्ते न स पापं श्लोकं शृणोति इत्यत्र अपयशं न शृणोति इत्यर्थः अर्थात् सर्वत्र कीर्तिमान् भवति तादृशः यः पूर्णताविशिष्ट जुहुं तत्र
यागे होमार्थम् उपयुज्यते तेन तावत् तादृशम् अपयशं सः तादृशम् अपयशं न प्राप्नोति इत्यर्थः। फलश्रुतिः यदस्ति सोऽपि अर्थवादः, तत्रापि अर्थवादवाक्यमस्ति। एवम् अत्रापि इदानीं रात्रिसत्रन्यायानुसारं फलं कल्प्यताम् इति उक्तमस्ति, प्रतिष्ठारूपं फलं तस्यापि अर्थवादत्वमेव, अर्थवादिकं फलं तस्यापि तावत् अर्थवादत्वात् तत्र फलश्रवणं भवति चेत् केवल अर्थवादः, प्रशंसा अर्थवादः इत्युक्ते प्रशंसा बोधकः तावदेव। एवमेव संस्कारे संस्कारे फलश्रुतिः कुत्र इत्युक्ते यदङ्क्ते यदाङ्क्ते चक्षुरेव भ्रातृव्यस्य वृङ्क्ते इति वाक्यं। यदाङ्क्ते चक्षुरेव भ्रातृव्यस्य वृङ्क्ते संस्कार विशेषे तस्य तावत् भ्रातृव्यस्य इत्युक्ते शत्रोः तावत् नाशं प्राप्नोति। यदङ्गते चक्षुरेव भ्रातृव्यस्य वृङ्क्ते, एतत् सामान्यरूपेण किं भवति, अन्येषां परपीडनार्थं यथा उपयुज्यते। इदानीं तत्र यज्ञाः भवन्ति, कदाचित् शेनादियागाः आभिचारसम्बद्धाः, अत्र किं भवति, तस्य तावत् भ्रातृव्य इत्युक्ते वैरिविशेषः, वैरिणां तावत् शत्रोः तावत् चक्षुरेव वृङ्क्ते। आज्यस्य संस्कारं यदा क्रियते तत्र किं भवति, फलश्रुति संस्कार आज्य संस्कारं यदा क्रियते तत्र यदङ्क्ते चक्षुरेव भ्रातृव्यस्य वृङ्क्ते इत्येवमाद्याः, अर्थात् भ्रात्रोः भ्रातृव्यस्य हननं, शत्रोः शत्रुनाशः, तादृशं फलं तावत् तत्र अनेन संस्कारेण भविष्यति इति। अर्थात् फलेपि एवं रूपेण वाक्यमस्ति, फले एवं रूपं वाक्यं किं वदति इत्युक्ते आर्तवादिकं फलं वदति, प्रशंसारूपं फलम् इत्युक्ते तत् कर्तव्यं, तादृशं तावत् तत्र अनुष्ठानं कर्तव्यम् इत्यत्र अर्थवादः प्रशंसां बोधयति। तादृशं वाक्यम् अत्र फले वा संस्कारे वा अथवा कर्मसु वा विद्यन्ते, तेन तावत् आर्तवादिकं फलं लभ्यते इति प्रदर्शयितुम् एतत् द्रव्ये कुत्र अस्ति, अनन्तरं संस्कारे कुत्र अस्ति, कर्मसु कुत्र अस्ति इत्यादिकं। कर्मणि फलश्रुतिः वर्म वा एतद्यज्ञस्य क्रियते यत् प्रयाजानुयाजा युज्यन्ते इत्याद्याः। अर्थात् वर्म वा एतद्यज्ञस्य क्रियते यत् प्रयाजा अनुयाजा युज्यन्ते इत्यत्र कर्मणि अपि कदाचित् फलश्रुतिः अस्ति चेत् तदपि किं भवति इत्युक्ते अर्थवादिकं फलं। यथा रात्रिसत्र अथवा पर्णमयी चूर्भवति इत्यत्र यत्र अर्थवादिकं फलम् उक्तमस्ति, तादृशं तावत् वाक्यं तथा वाक्यानि तत्र वेदे उपलभ्यन्ते। एवं रूपेण फलश्रवणम् आर्तवादिकं फलं श्रवणं भवति इति अनेन द्योतयितुं बोधयितुम् एवं प्रकारेण तत्र उदाहरणं दत्तमस्ति। अतः संस्कारकर्मणः पृथक् संकीर्तनात् इत्यास्तां तावत्। एवं प्रकारेण भवद्भिः इतः पूर्वं फलश्रवणं तत्र श्रुतमस्ति, फलस्य तावत् वाक्यं श्रुतमस्ति, प्रतिष्ठारूपं फलम् इत्यादिकं। तादृशं फलं किमस्ति इत्युक्ते आर्तवादिकं फलम्। तदपेक्षया तत्र दशपूर्णमासयागे साक्षात् स्वर्गरूपं फलम् अधिकारवाक्येन विहितमस्ति। तादृशं फलं परित्यज्य आर्तवादिकं फलं वा विश्वजिज्ञायेन स्वर्गादिफलं वा कल्पनम् अनुचितम् इति प्रदर्शयितुं तत्र साक्षात् समित्यागेन स्वर्गं भावेत्। दर्शपूर्णमास प्रयाजादिभिः उपकृताभ्यां दर्शपूर्णमासाभ्यां स्वर्गं भावेत् इति तत्र तावत् प्रयाजादीनां पञ्चप्रयाजानां दर्शपूर्णमासाङ्गत्वं प्रकरणप्रमाणेन भवति इति प्रदर्शितमस्ति। अनन्तरं प्रकरणस्य क्रियैव विषयत्वनिरूपणम्। प्रकरणं तावत् क्रियया एव भवति इति विचारः अग्रे वर्तते।
प्रायः मया प्रदत्तः विषयः अधिकः अस्त्येव, तथापि समयानुसारम् इदानीमेव समयः जातः। अत्रैव उपसंहारं करोमि। अग्रे पुनः प्रकरणं क्रियया एव विनियोजकं, क्रियया एव भवति इति विचारः अग्रे अस्ति। प्रकरणं कुत्र भवति इत्युक्ते क्रियां विना प्रकरणस्य तावत् कथं भावाकांक्षा इत्युक्ते क्रियायां विनियोगः अपेक्षते। क्रिया नास्ति चेत् कथं भावाकांक्षा पूर्णं न भवति इति प्रदर्शनम् अग्रे भवति। अतः तस्मिन् विषये श्वः चिन्तयामः। कार्यक्रमस्य अस्य अध्यक्षाः अस्माकं प्रियतमाः ज्येष्ठाः, मम ज्येष्ठाः गुरु समानाः अस्माकम् आचार्याः TS नारायण महाभागाः, तेभ्यः नमो वाकान् इतीर्य अहं विरमामि। धन्यवादाः आचार्याः। अत्र वाक्यप्रमाणस्य च प्रकरणाद्यपेक्षया प्राबल्यम्, अनन्तरं प्रकरणलक्षणं, प्रकरणप्रमाणस्वरूपम्, उभयाकाङ्क्षा नाम का, तत्रापि अत्र फलम् अङ्गस्य फलं नैव भवति। तत्र विश्वजन्यायः, रात्रिसत्रन्यायः, एतत् सर्वं समालोच्य आचार्यैः अद्भुतरूपेण पाठितं। एतेभ्यः धन्यवादान् व्याकुर्मः। अधुना स्यूतम् अद्य समाप्यते। श्वः एवमेव श्वः प्रातः 8 आचार्याः आगमिष्यन्ति, पाठयिष्यन्ति। कृपया सर्वे आगच्छन्तु। अधुना शान्तिपाठः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यङ्करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। बहिः ज्यूस् व्यवस्था कृता अस्ति अद्य, यथा पूर्वम् इति नास्ति, किञ्चित् भिन्नमस्ति। स्वीकृत्य गच्छन्तु इति प्रार्थना। ज्यूस् श्वः प्रातः यथा पूर्वम्।